अनुभवः वा? ओम ध्वनि श्रूयते महोदयः? हरि ओम। भवतां चित्रं नावलोक्यते। महोदय अस्माकं ध्वनि श्रूयते तत्र? मेलो इदानीं दृश्यते वा? आम्, अधुना अधुना दृश्यते। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। मान्यमान्याः महोदयाः, विविधशास्त्रेषु निष्णाताः कृतभूरिपरिश्रमाः अनितर साधारणबुद्धिसम्पन्नाः डॉक्टर टी रामानुजन महोदयाः, भवतां वैदुष्यम् अस्माभिः पूर्वमेव अवलोकितं दृष्टं च। अद्यापि भवन्तः सम्पूर्णानंद संस्कृत विश्वविद्यालये संस्थापिते सर्वकारपक्षतः भारतीय ज्ञान परंपरा केन्द्रे वेदेषु शिल्पशास्त्र विषयमाश्रित्य व्याख्यानं कर्तुं समागताः सन्ति। भवतां हार्दिकं स्वागतम् अभिनन्दनं व्याहरामि। केन्द्रपक्षतः सम्पूर्णानंद संस्कृत विश्वविद्यालय पक्षतः अपि भगवतो विश्वनाथस्य महत्या कृपया इदं कार्यं संजायमानं विद्यते। ततः अचिरमेव अहं भवतां व्याख्यानं सर्वे अत्र शृण्वन्तु आनन्दिताश्च भवन्तु इति धिया अहं भवतः अनुरुन्धे यत् भवन्तः स्वकीयेन वैदुष्यपूर्ण व्याख्यानेन अस्मान् अभिषिञ्चन्तु इति। महोदयाः धन्यवादः। पूर्व सत्रे अस्माभिः वेदेषु शिल्पशास्त्रविषये किञ्चित् प्रारब्धमासीत्। अद्य तस्यैव अनुवृत्तिः भवति। तत्र वेदाङ्गेषु विशिष्य कल्पशास्त्रे शिल्पविषये यत्किञ्चित् उक्तं यदस्ति तत् पश्यामः। अनन्तरं तस्य विनियोगं च शुल्बसूत्रादिषु भवति। अतः तदपि अद्य पश्यामः। तद्दिने यावत्पर्यन्तं कृतं तस्य केवलं पुनः स्मारणार्थं ऋक्सामयो शिल्पे सह इत्यादि मन्त्रेषु ऋक्सामशिल्पधारित्वात् ब्रह्मरूपत्वं वेदरूपत्वं कृष्णाजिनस्य अस्ति। सोमयागे दीक्षितः यजमानः कृष्णाजिनेन सम्पर्कं साध्नुयात्। तत्र आस्तीर्णस्य कृष्णाजिनस्य आरोहणम् अनन्तरम् अन्येन कृष्णाजिनेन प्रावरणं च कर्तव्यम् इति तत्र उच्यते। तेन ब्रह्म अवरुन्धे ऋक्सामे एव अवरुन्धे इति श्रुतिर्वक्ति। अस्मिन् विषये अन्योपि अवधेयः अंशोऽस्ति। ऋग्वेदस्य दयानन्दसरस्वतीनां वेदभाष्ये परशतं स्थलेषु ते सामान्येन यज्ञशब्दस्य द्वेधा अर्थं विवृण्वते। एकम् अग्निहोत्रादि अश्वमेधपर्यन्तम् इत्येकं, द्वितीयं सामान्येन ज्ञान योग शिल्पादयः ते अपि यज्ञशब्दस्य अर्थाः इति ते स्वव्याख्याने वदन्ति। अतः परशतं स्थलेषु यज्ञशब्दस्य शिल्पादिबोधकत्वं तैर्विवृतमस्ति। कांश्चन स्थलान् अहम् अत्र प्रदर्शितवान्। तत्र ऋग्वेदे विभिन्नसूत्रेषु सूक्तेषु तैः एवं लिख्यते, अथ शिल्पिभिः सेनादिषु प्रयुक्तः अग्निः कथं भूतः सन् किं करोति इत्युपदिश्यते। अन्यत्र ऐश्वर्ययुक्तस्य स्वामिनः शिल्पविद्याक्रियाकुशलस्य शिल्पिनश्च कर्माण्युपदिश्यन्ते। एवं विभिन्न अवतारिकासु सूक्तानां प्रारम्भे अथ शिल्पकुशलाः मेधाविनः किं कुर्युः इत्युपदिश्यते। अथ शिल्पदृष्टान्तेन सभा सेनापतिकृत्यम् उपदिश्यते। एवं मनुष्यैः वैद्यशिल्पपुरुषार्थिनः किमर्थं सेव्याः इत्युपदिश्यते इत्यादि शिल्पविषयमाः, विद्युद्विषये शिल्पविषयमाः इत्यादि बहुत्र दृश्यते। अतः अस्माकम् एवं ज्ञायते, यद्यत् परा विद्या वा अपरा विद्या वा नास्ति,
अपि तु वैदिकवाङ्मये संस्कृतवाङ्मये विद्यास्थानेषु लभ्यते तत्सर्वं शिल्पशब्देन व्यवहारार्हम् इति ज्ञातुं शक्यते। तत्र विभिन्नप्रकाराः सन्ति इति स्पष्टमेव भवति। अतः ते तत्र कानिचन वाक्यानि मया उद्धृतानि। दिवः इति शब्दस्य व्याख्यानं कुर्वाणाः दयानन्दसरस्वतीमहाभागाः सुशिक्षया ईश्वरधर्मशिल्पयुद्धविद्यापरोपकारादिप्रकाशात् इति द्विशब्दस्य दीप्त्यर्थत्वम् अस्ति। दिवधातोः दीप्ते शब्दार्थः विद्यते। तत्र सुशिक्षया ईश्वरधर्मशिल्पयुद्धविद्यापरोपकारादिप्रकाशनम् इति। एवं मनीषिभिः इति शब्दस्य मेधाविभिः विद्वद्भिः शिल्पिभिः इति तैः व्याख्यातम्। मनीषी इति मेधावी नामसु पठितम् इति निघण्टुमपि उद्धरन्ति तत्र। एवम् अश्विना इत्यस्य अश्विनाविव सकलशिल्पविद्या व्यापिनौ। तत्र आकारस्य सुपां सुलुक इति आकारादेशः इति व्याकरणमपि प्रदर्शयन्ति। एवं यज्ञं ग्राह्यशिल्पादि सिद्धिकरम् अस्मभ्यं शिल्पक्रियाकारिभ्यः इत्यादि विभिन्नस्थलेषु नान्द्यम् इति शब्दविवरणेपि नन्दयितुं समर्थयितुं योग्यं शिल्पज्ञानं युवां वहतम् इति अश्विनौ तत् प्रार्थ्यते। एवं देवताता इति शब्दविषये शिल्पक्रिया यज्ञसम्पत्तिहेतु द्विवचनं तत्र यद्वा देवान् विदुषः दिव्यगुणान् वा तनुतः तौ अश्विनौ इति व्याख्यान्ति। एवम् अश्विना जलाग्नि इव शिल्पिनौ यदता इत्यत्र यष्टारौ संगन्तारौ कण्वाय धर्मात्मने मेधाविने शिल्पिने इत्यादि बहुत्र वेदेषु शिल्पशब्दः अभिमतः तथैव व्याख्यातः। तस्य बहु व्यापिरूपेण अर्थः विभिन्नकलासु ग्राह्यः इति सामान्येन दृष्टम्। एवम् उवटभाष्ये महीधरभाष्ये एवं विभिन्नप्रकारकग्रन्थेषु अस्माकम् एवमेव शिल्पशब्दस्य वेदेषु अर्थः दृश्यते इत्यत्र सर्वेषां संवादोऽस्ति इत्यर्थं। तत्र केचन अत्र पश्यन्तु ओटभाष्ये शुक्लयजुर्वेदीय ओटभाष्ये सुरूपे सुशिल्पे यद्वै प्रतिरूपं तच्छिल्पम् अन्योन्यं प्रतिरूपे इत्यर्थः इति। यद्वै प्रतिरूपं तच्छिल्पम् इति श्रुतेः महीधरोऽपि ओटव्याख्याने महीधरभाष्ये सर्वत्र एवमेव दृश्यते। श्रुतिमेव आधारीकृत्य ते शिल्पे चातुर्ये तद्रूपे भवतः यद्वै प्रतिरूपं तच्छिल्पम् इति श्रुतेः इति बहुत्र एवं विभिन्नसूक्तेषु अस्माकम् एवं लभ्यते। अन्यच्च सामान्येन शतरुद्रीयम् इति अध्यायः सर्वत्र दृश्यते। कृष्णयजुर्वेदे अस्ति, शुक्लयजुर्वेदे विद्यते, विभिन्नवेदेषु विभिन्नशाखासु दृश्यते। तत्रापि महीधरभाष्ये पश्यामः तक्षाणः शिल्पजातयः तक्षभ्यो नमः इत्युक्ते शिल्पजातयः तेभ्यो नमः। रथकारेभ्यश्च वो नमः इत्यस्ति। रथं कुर्वन्ति इति रथकाराः। सूत्रधारविशेषाः तेभ्यो वो नमः। कुलालयेभ्यः कुलालाः कुम्भकाराः तेभ्यो नमः। कर्माराः लोहकाराः तेभ्यो वो नमोऽस्तु। निषादाः गिरिचराः मांसाशिनः भिल्लाः तेभ्यो नमः। पुञ्जिष्टाः पक्षिपुञ्जघातकाः पुल्कसादयः तेभ्यो वो नमः। शुनः नयन्ति इति ते श्वन्यः श्वकण्ठबद्धरज्जुधारकाः श्वगणिनः इत्यादि श्वनिभ्यश्च एवं श्वगणिभ्यश्च इत्यादि शब्दः अस्ति। नयतेः ह्रस्वः आर्षः तेभ्यो नमः। एवं मृगयवः मृगान् कामयन्ते ते मृगयवः। इदं युः इदं कामयमानः इति निरुक्तं तत्र प्रमाणयन्ति। सुप आत्मनः क्यचिति क्यत्वत्यान्तः इति पाणिनिसूत्रमपि प्रदर्शयन्ति। एवं रूपेण मृगयवः लुब्धकाः तेभ्यो वो नमः इत्यादि। अतः विभिन्नकलाकाराः विभिन्नवृत्तिस्थाः ते सर्वे शिल्पिशब्देन सामान्येन उच्यन्ते इत्यपि अस्माभिः द्रष्टुं शक्यते। एवम् अग्रे पुरुषमेधेपि एवम् अस्ति, तदपि अग्रे नयामः। एवं रूपेण अश्वमेधमन्त्रेपि शिल्पः इति कस्यचित् पशोः नाम तत्र शिल्पो वैश्वदेवः इति मन्त्रे विद्यते। तर्हि शिल्पः विचित्रवर्णः वैश्वदेवः विश्वदेवदेवत्यः इति महीधरभाष्ये लिखिते। एवमेव भट्टभास्करेणापि कृष्णयजुर्वेदे व्याख्यातं। तर्हि अग्रे एवं किञ्चित् पश्यामः अग्निचयनादिविषये। एतत् तावत् वेदे यदस्ति इति दृष्टं। वेदाङ्गेषु
शिल्प वास्तु अवास्तु यज्ञवास्तु स्थपति कारू शुल्ब कर्मकारादि शब्दाः वेदेषु बहुत्र उपलभ्यन्ते। तत्र विशिष्य शुल्बसूत्रेषु मानार्थकत्वं शुल्बधातोरस्ति, शुल्बमाने इति धातुरस्ति। शुल्बं ताम्रमित्यपि उणादिसूत्रेषु दृश्यते। शुल्बशब्दस्य ताम्रलोहवाचकत्वमप्यस्ति इति तत्र पश्यामः। किन्तु अत्र शुल्बशब्दः माने तत्र परिमाणस्य अवगत्यर्थं मानार्थमेव प्रयुज्यते काचित् रज्जुः, तस्य शुल्ब नाम्ना प्रसिद्धिः व्यवहारः भवति। आपस्तम्भादि तत्र यज्ञचिति वेदी इत्यादि निर्माणाय मानस्य आवश्यकता अस्ति। तदर्थं या रज्जुः उपयुज्यते सा शुल्बशब्देन उच्यते। शुल्बसूत्रे आपस्तम्भादि श्रौतसूत्रकाराः इमम् अंशं सम्यक् निरूपितवन्तः। बहुप्रकाराः यज्ञचितयः यजमानस्य अभीष्टकामनानुगुणं ते विधीयन्ते। तत्र कश्चन अंशः अद्य मया विव्रियते शयनानां विषये। एतत्तु तैत्तिरीयसंहितायां पञ्चमकाण्डे दृश्यते। छन्दश्चितञ्चिन्वीत पशुकामः पशवो वै छन्दागुंसि पशुमानेव भवति। श्येनचितञ्चिन्वीत स्वर्गकामः श्येनो वै वयसां प्रतिष्ठः श्येनेव भूत्वा स्वर्गं लोकं पतति। तृतीयं कङ्कचितञ्चिन्वीत यः कामयेत शीर्षण्वानमुष्मिन् लोके स्यामिति शीर्षण्वानेवामुष्मिन् लोके भवति। चतुर्थ पंचमौ अलजचितञ्चिन्वीत चतुस्सीतं प्रतिष्ठा कामश्चतस्रो दिशो दिक्ष्वेव प्रतिष्ठति। प्रौगचितञ्चिन्वीत भ्रातृव्यवान् प्रैव भ्रातृव्यान् नुदते। उभयतः प्रौगञ्चिन्वीत यः कामयेत प्रजातान् भ्रातृव्यान् नुदेय प्रतिजनिष्यमाणानि ते प्रैव जातान् भ्रातृव्यान् नुदते प्रतिजनिष्यमाणानि। एतत् उभयतः प्रौगचयनस्य। अनन्तरं रथचक्रचितञ्चिन्वेद भ्रातृव्यवान् वज्रो वीरथो वज्रमेव भ्रातृव्येभ्यः प्रहरति। द्रोणचितञ्चिन्वेदान्नकामो द्रोणेवान्नं ह्रियते सयोन्येवान्नमवरुन्धे। अनन्तरं समोह्यञ्चिन्वेद पशुकामः पशुमानेव भवति। परिचाय्यञ्चिन्वेद ग्रामकामो ग्राम्येव भवति। श्मशानचितञ्चिन्वेद यः कामयेत पितृलोकरुध्नुयामिति पितृलोक एवर्ध्नोति। अत्र प्रायः 10-11 प्रकाराः चितयः श्रुतौ ईदृशफलं यः इच्छति सः अनेन आकारेण अग्निं चित्वा तस्मिन् स्वस्य यागस्य प्रवर्तनं कुर्यात् इति तत्र उच्यते। एवं न केवलं तैत्तिरीये, यजुर्वेदे तैत्तिरीय काठक कपिष्ठलकठ मैत्रायणी संहितादिषु एवं शुक्लयजुर्वेदभूतवाजसनेये शतपथे च अग्निचयन ब्राह्मणादिषु विहिताः विभिन्नाकारचितयः। तत्र तेषां निर्माणाय वास्तुशिल्पादिज्ञानम् आवश्यकम्। यथा तत्र एवमुच्यते साहस्रञ्चिन्वेद प्रथमञ्चिन्वानः। प्रथमदिने सहस्रम् इष्टकाः उपधेयाः। अनन्तरं द्वितीयदिने द्विषाहस्रञ्चिन्वीत द्वितीयञ्चिन्वानः इत्युच्यते। त्रिषाहस्रञ्चिन्वीत तृतीयञ्चिन्वानः। दिनमेकं सहस्रम् इष्टकाः उपधेयाः भवन्ति। तेषाञ्च उत्सेधः उच्छ्रायः एवम् उच्यते। जानुदघ्नञ्चिन्वीत प्रथमञ्चिन्वानः। जानुसमम् आगच्छेत् यदा सहस्रम् इष्टकाः उपहिताः भवन्ति। नाभिदघ्नञ्चिन्वीत द्वितीयञ्चिन्वानः इत्युच्यते। यदा द्विसहस्रं भवति इष्टकानाम् उपहितानां तर्हि तेषाम् उत्सेधः नाभिसमं स्यात्। एवं ग्रीवदघ्नञ्चिन्वीत तृतीयञ्चिन्वानः इत्यस्ति। सहस्रत्रयम् इष्टकानाम् उपधानं यदा भवति ग्रीव समान उच्छ्रायः तस्य कण्ठपर्यन्तं सः आगच्छति इत्यर्थः। तत्र जानुदघ्न नाभिदघ्न ग्रीवदघ्न उच्छ्रायं क्रियेत। तत्र मानविषयकज्ञानमन्तरा तन्न सम्भवति। इष्टकानाम् आकारभेदाश्च ज्ञेयाः भवन्ति। अतः एतदर्थमेव अस्मिन् विषये किञ्चित् विवरणं पश्यामः। तत्र अग्निचयनादिषु शिल्पकार्यं वेद्यादिनिर्माणञ्च शुल्बसूत्रोक्तं विद्यते। तत्र दृष्टान्तत्वेन केचन अस्मिन् व्याख्याने उच्यन्ते। दर्शपूर्णमासादिषु इष्टिषु यद्वा पशुषु पशुयागेषु सोमादिषु यत् वैधं महाग्निचयनम् अस्ति आधानार्थम्, एवं काम्यचयनान्यपि छन्दश्चितादि श्मशानचित्तपर्यन्तं काठकाग्निषु सावित्र नाचिकेत चातुर्होत्र वैश्वसजाः, एवं इष्टिषु दिवश्येनयः अपाघाः इत्यादयः अस्माभिः विव्रियन्ते अस्मिन् व्याख्याने।
तेन किं भविष्यति विभिन्नप्रकारक आकारज्ञानं परिमाणज्ञानं तेषां निर्माणं तैः कार्यकरणम् इत्यादि सर्वं शिल्पसूत्रेषु अस्माभिः द्रष्टुं शक्यते। अपि तु तेषां शिल्पत्वं तत्र तत्र उक्तमस्ति इति कृत्वा वास्तु वा भवतु शिल्पादिनिर्माणं भवतु विभिन्नवृत्तयः भवन्तु सर्वेपि शिल्पशब्देन गृह्यन्ते इति ज्ञायते। एवं तैत्तिरीयब्राह्मणे वाजसनेये च पुरुषमेधप्रकरणे पशुत्वेन निर्दिष्टाः विभिन्नवृत्तिनिष्ठाः यथा कर्मारः कुलालः पुञ्जिष्ठः मृगयोः निषादः इत्यादि उच्यते खलु। विभिन्नवृत्तिनिष्ठाः विविधगुणयुक्ताश्च कलाकाराः तत्र पशुत्वेन निर्दिश्यन्ते। ते च अग्रे प्रदर्श्यन्ते। अस्माभिः सा पट्टिका कृता विद्यते, तस्मात् किञ्चित् झटिति ज्ञानं सम्पादयितुं शक्यम्। येषां वृत्तिः शिल्पशब्दार्थे अन्तर्भवति तद्विषयकग्रन्थाश्च शिल्पशास्त्रत्वेन व्यवहर्तुं योग्याः तथैव दृश्यन्ते च। तत्र सत्त्वरजस्तमसां गुणानामपि शिल्पादिकर्मभिः सह सम्बन्धो विद्यते। तत्र च गहनम् अध्ययनं शक्यते कर्तुं। श्रीमद्वेदान्तदेशिकैः सूर्योदयम् इति नाम्ना नाटकं तैः निर्मितमस्ति। तत्र बहु समीचीनतया एतद् विवृतं विद्यते। तदपि आगामि व्याख्यासु अस्माभिः प्रस्तोष्यते। अतः अत्र अग्निचयनविषये भाष्यकाराणां मतेन कथम् अस्य अर्थः ज्ञातव्यः इति ज्ञातुं शक्यते। प्रथमं छन्दश्चितं चिन्वीत इत्यासीत्। छन्दश्चितम् इत्यादयः विधयः चिन्वीत चिन्वीत इति सर्वत्र यत्र विधिलिङ् श्रूयते ते विधयः भवन्ति। छन्दोभिः चीयते इति छन्दश्चित्, कर्मणि आख्यायाम् इति क्विब् भवति। अत्र सामर्थ्यात् अवधारणं गम्यते छन्दोभिरेव इति। यद्यपि छन्दश्चितं चिन्वीत इत्यस्ति, छन्दागस्युपदधाति इत्यपि विधिर्विद्यते। तैरेव तत्र मन्त्राः श्रुतौ पूर्वं संहितायां दृश्यन्ते। अग्निर्मूर्धा दिवः ककुत्पति पृथिव्यायम् इत्यादि। तैः मन्त्रैः सर्वः अग्निः चीयते। अत्र केषाञ्चन अभिप्रायः एवमस्ति, अन्ये आहो छन्दोभिरेव न इष्टकाभिः, तेषाम् अवधारणमपि अत्र गम्यते इति भावः। छन्दशब्दस्य मन्त्रवाचित्वात् मन्त्रैरेव अग्निर्मूर्धा इत्यादिभिः चीयते। सर्वैः मन्त्रैः इत्यपरे छन्दसां पशुसाधनत्वात् पशुमान् भवति। अत्र फलत्वेन यदुक्तं छन्दश्चितं चिन्वीत पशुकामः इति। अतः छन्दसां पशुसाधनत्वं प्रसिद्धमस्ति इति कृत्वा पशुमान् भवति छन्दश्चितं चिन्वानः यजमानः इति। एवं शेनचितं चिन्वीत इत्यत्र शेन इव चीयते, वक्रपक्षः व्यस्तपुच्छः इति। तत्र क्विप्रत्ययः अपूर्ववदेव भवति। नित्य एव न अत्र कामसंयोगः। शेनचितं चिन्वीत स्वर्गकामः इत्युच्यते। उक्तं च शेनचिदग्नीनाम् इति। तत्र पतिष्ठः शेनो वै वयसां पतिष्ठः शेन एव भूत्वा स्वर्गं लोकं पतति इति फलं तत्र प्रदर्श्यते। पतिष्ठः इत्यस्य पतितृतमः पक्षिणां मध्ये तुरिष्ठे मे यस्सु इति इष्टं लोपः भवति। अतः पतितृतमः इत्यस्य पतिष्ठः इत्येव रूपं सञ्जातम्। कङ्कचितम् इत्यत्र कङ्कः इव चीयते। शेनभेदः अयं पक्षी कङ्को नाम। वर्षीयांसौ पक्षौ पुच्छात् वक्रौ सन्नं पुच्छं दीर्घ आत्मा मण्डलशिरश्च। अद्यत्वे प्रायः अस्माभिः इण्टर्नेट् मध्ये बहुत्र एतत् ग्रहीतुं शक्यं। तादृशचित्रमपि लभ्यते। तदपि अग्रे अस्माभिः योजयिष्यते। तेन किं भवति, केन आकारेण अग्नेः चयनम् इष्टकाभिः क्रियेत इत्यत्र यद्यत् तत्र पक्षिनाम वा प्राणिनाम वा उक्तं भवति, तस्य ज्ञानमप्यपेक्षितं। तादृश आकारार्थं विशिष्टप्रकारेण इष्टकानां निर्माणमपि करणीयं भवति। तत्र शिल्पशास्त्रस्य प्रयोगः विशेषेण भवति। एकैकस्य आकारः भिन्नः, अपि तु सर्वेषां सहस्रं द्विसहस्रं त्रिसहस्रम् इति तु उक्तमस्ति। यदि केन आकारेण इष्टका निर्माणे कृते तेषाम् एवं रूपेण यत्पर्यन्तं जानुदग्घन नाभिदग्घन ग्रीवदग्घनपर्यन्तं 100 द्विसहस्रं त्रिसहस्रम् इति भवितुमर्हति इत्यादि विषये तत्र शिल्पशास्त्रस्य ज्ञानं वास्तवादिज्ञानम् उपयुक्तं भवति। एवं कङ्कचितम् इत्यस्य शीर्षण्वानेवामुष्मिन् लोके भवति इति वदति श्रुतिः।
शीर्षण्वानित्यस्य प्रशस्तशिरस्कः प्रभूतत्वेन उच्छ्रितत्वं शिरसः प्रशस्तत्वं उच्छ्रितशिरस्कः तथा पक्षी वर्तते तस्य आकार एव अस्माकं यदा अग्निः चीयते तर्हि तेन तत् सदृशं फलं लभ्यते एवम् अलजचितं चिन्वीत अलजो नाम कश्चन पक्षी भासाख्यः टङ्कसमानाकृति पक्षिविशेषः स इव चीयते इति अलजचितं चिन्वीत चतुस्सीतम् इत्युच्यते तत्र द्वादशत्वस्य प्रत्याम्नानात् चतुष्टयं प्रायेण द्वादश सुसीतासु भवति इति सामान्योऽयं नियमः औत्सर्गिकः सीता नाम लाङ्गलपद्धतिः सीता लाङ्गलपद्धतिः इति कोशे दृश्यते तत्र कर्षणं करणीयं भवति यज्ञवेदी कृते निर्धारितस्य स्थानस्य शुद्ध्यर्थं हलैः कर्षणं क्रियते तत्र प्रत्येकं हलस्य कर्षणात् या रेखा रूपेण दृश्यते भूमौ तस्याः सीता इति नाम भवति द्वादशसु सीतासु भवति इति औत्सर्गिकः अस्मिन् तावत् अलजचितं चिन्वित चतुस्सीतं कुर्यात् इति तत्र विशेषः उक्तोऽस्ति अतः द्वादशत्वस्य प्रत्याम्नानात् चतुष्टयम् अस्मिन् विद्यते तिसृणां स्थाने एकैका सीता भवति अत्र विधौ कश्चन विशेषोऽपि दृश्यते अनन्तरं प्रउगचितं चिन्वीत इत्यस्ति प्रउगं नाम अनोमुखं शकटं वर्तते अनसा तत्र ध्रियमाणं यत् शकटमस्ति तस्य अनः इत्यपि शब्दो विद्यते अनः शब्दः सकारान्तः अनोमुखं तत्र किं भवति पृष्ठभागे विस्तृतं भवति पूर्वत्र यत्र बलिवर्धः तं नयति तत् स्थाने सङ्कुचितः इव आयाति तादृशरूपम् अनोमुखं यावान् अग्निः सारत्निप्रदेशतः द्विस्तावतीं भूमिं चतुरश्रं कृत्वा पूर्वस्याः करण्याः अर्घात् श्रोणीं प्रत्यालिखेत् अत्र तावत् सुलभनियमाः प्रदर्श्यन्ते किञ्चित् रेखा इत्यादि करणीयं भवति भूमौ रेखा इत्यस्य रेखा इत्येव प्रौग आकारः दृश्यते तदेव चीयते किञ्चित् ट्रयाङ्गुलर् रूपेण प्रारम्भे भवति साक्षात् त्रिकोणात्मकत्वं नास्ति अपि तु बलिवर्धस्य स्थानार्थं प्रायः तत्र 10-12 अङ्गुलाः मध्ये निक्षिप्यन्ते अपि तु तावत्पर्यन्तं सङ्कुचितः आयाति इत्यर्थे प्रउगशब्दः प्रयुक्तोऽस्ति अतः अस्मात् एवं रूपेण अग्निचयनेन प्रणुदते भ्रातृव्यान् शत्रून् प्रणुदते तत्र फलमपि प्रदर्शितं तत्र उभयतः प्रौगम् इति अन्यतरः आकारः एव उभयोः अन्तयोः प्रौगस्यैव आकारः यस्य सः उभयतः प्रौगः मध्ये विस्तीर्णतया विमुखे शकटे तदर्धं पूर्वोक्तप्रमाणं क्षेत्रं चतुरश्रं विहृत्य पूर्वापरयोः करण्योः अर्धान्तात् दक्षिणोत्तरयोः अन्तर्निपाते मध्ये उभयतः प्रौगं दृश्यते तत्र कथं निर्माणं स्यात् ईदृशरूपं तत्र भूमौ इत्यर्थमपि तत्र निर्देशः कृतो विद्यते शुल्बसूत्रेषु एवम् अस्मात् मध्ये उभयतः प्रौगं यदा भवति जातान् भ्रातृव्यान् प्रणुदते पूर्वमेव ये जाताः सन्ति शत्रवः तान् नाशयति जनिष्यमाणानपि प्रतिनुदते उत्पत्तिनिरोधेन अनुत्पन्नानेव करोति भविष्यत्काले शत्रुः नोत्पत्स्यते एव यः उत्पन्नोऽस्ति तं नाशयति इति फलद्वयं प्रजातान् भ्रातृव्यान् नुदते प्रतिजनिष्यमाणान् इति श्रुतिर्वक्ति ईदृश विभिन्न आकारस्य विभिन्नफलसंयोगः विनियोगविशेषत्वेन प्रदर्शितः तस्य साधनार्थम् अस्माकं शिल्पज्ञानम् अपेक्षितं रथचक्रचितं चिन्वीत इत्यस्ति तस्य चक्रमिव चीयते इति रथस्य चक्रमिव चीयते स एव कुप्रत्ययः वज्रवत् जयसाधनं रथः अतः वज्रो वै रथः इति तत्र अग्रे वाक्यमस्ति अर्थवादत्वेन विद्यते तत्र अवयव अवयविनोः अभेदोपचारात् चक्रमेव रथः इत्युच्यते रथाङ्गं चक्रं भवति तथापि अवयविनोः अभेदेन वज्रो वै रथः इत्येव चक्र आकार एव अत्र इष्टः रथाकारः नेष्टः अपि तु रथस्य प्रधानमङ्गं चक्रमस्ति इति कृत्वा अभेदोपचारेण
वज्रो वै रथः वज्रो वै चक्रम् इति स्यात् इति भाष्यकारः विवृणोति। अनन्तरं द्रोणचितं चिन्वीत यत्र अन्नम् आह्रियते तत् द्रोणम् इत्युच्यते तदिव चीयते। ततो मण्डलः चतुरश्रो वा पूर्ववत् पिबति सयोन्येवास्म कारणसहितमेव अन्नम् अवरुन्धे तत्र फलमपि प्रदर्शितं। समूह्यं चिन्वीत दिग्भ्यः पुरीशम् अस्मिन् इति अधिकरणेऽन्यत् प्रत्ययः अग्नौ परिचाय्य इत्यादौ निपातितम्। अग्रे परिचाय्यं चिन्वीत इत्यपि विद्यते। चतुर्दिक्षु चात्पालाः भवन्ति तेभ्यः पुरीशमूहन्ति इति विज्ञायते। मृदेव समूह्य चीयते इति केचन वदन्ति। एवम् एतत्तु चतुरश्रात्मकमपि भवितुमर्हति सतोमण्डलात्मकमपि भवितुमर्हति। एवं परिचाय्यं चिन्वीत परितः प्रदक्षिणं चीयन्ते इष्टकाः इति परिचाय्यं तत्रैव निपातितं पाणिनिना सूत्रे अग्नौ परिचाय्य इत्यादि तत्रैव निपातितम्। आहुश्च मध्यमां स्वयमातृणां प्रदक्षिणम् इष्टकागणैः परिचिनोति कर्षणादिकमपि मण्डलाकारम् इति केचित् वदन्ति इति। एवं श्मशानचितं चिन्वीत श्मशानानि विषमाकाराणि चतुरश्राणि परिमण्डलानि च तद्वत् चीयते इति। तत्र द्रोणचित् समानम् अन्यत् इत्यादि। पितृलोके यः समृद्धिमिच्छति सः श्मशानचितं चिन्वेत इत्युक्तम् विद्यते। एतत्तु एवं भट्टभास्करेण विवृतं। अस्यैव सायणभाष्येपि यदि पश्यामः तैः सूत्रमपि योजयित्वा व्याख्यायते। तत्र तैः एवं प्रदर्श्यते एतैर्मन्त्रैः साध्यम् उपधानं विधित्सुः आदौ कानिचित् काम्यचयनानि दर्शयति यदुक्तं सूत्रकारेण इति। एतत्तु आपस्तम्भेन सूत्रे उक्तमस्ति। छन्दश्चितं चिन्वीत पशुकामः इति विज्ञायते सर्वैः छन्दोभिश्चिनुयादित्येकं प्राकृतैः इत्यपरं द्वेधा पक्षाः सन्ति तदिदं विधत्ते। छन्दश्चितं चिन्वेत पशुकामः पशवो अभिछन्दागं शुष्मान् एव भवति इति। अग्निर्मूर्धा दिवः ककुति इति अनुवाकोक्ताः नानाछन्दोयुक्तमन्त्राः तैरेव चितः न तु यजुर्भिः इति। छन्दश्चितः अग्निः तादृशम् अग्निं पशुकामः चिनुयात्। अनन्तरं यत्र सूत्रकारेण उक्तं शेनचितं चिन्वीत सूर्यकामः इति विज्ञायते वक्रपक्षः व्यस्तपुच्छो भवति पश्चात् प्राङ् उदूहति पुरस्तात् प्रत्यङ् उदूहति एवमेव हि वयसां मध्ये पक्षनिर्नामो भवति इति विज्ञायते। तदिदं विधत्ते शेनचितं चिन्वीत सूर्यकामः इति। एवं रूपेण शेन एव शेनवत् शीघ्रगाम्येव भवति। शेन एव भूत्वा इति वाक्यमस्ति। यजमानः शेनो न भवति अपि तु शेनगुणवान् भवति। शेनवत् शीघ्रगामी भवति इत्यर्थः ग्राह्यः इति। एवं लक्षणया कुत्रचित् अर्थः ग्राह्यः इत्यपि भाष्ये विव्रियते। यदुक्तं सूत्रकारेण। अनन्तरं कङ्कचित् अलजचित् इति शेनचिता व्याख्यातौ। कङ्काख्यपक्षिणः एवम् अलजाख्यपक्षिणश्च आकारे महान् भेदो नास्ति शेनात्। तथा तदिदमुभयं क्रमेण विधत्ते इति। कङ्कचितं चिन्वीत यः कामयेत् तत्र कामनाभेदोऽस्ति तथा आकारे भेदः स्यात् इति। यः शीर्षण्वान् अमुष्मिन् लोके स्याम् इति कामयेत् तेन कङ्कचितं कङ्कचित् अग्निः चाय्यः भवति। शीर्षण्वानेव अमुष्मिन् लोके भवति। एवम् अलजचितं स्यात् कङ्क अलजौ शेनस्यैव अवान्तरजातिभेदौ। तत्र कङ्कस्य शिरः मण्डलाकारम् अलजस्य तु पादयोर्विशेषः। अत एव पादस्थानीयासु सीतासु द्वादशसङ्ख्याम् अपोद्य चतुस्सङ्ख्यां ब्रूते। तस्य किञ्चित् कारणमपि विवृणोति सायणाचार्य। तत्र कङ्कचिता स्वर्गलोके शीर्षण्वान् सर्वेषां मध्ये उन्नतशिरस्कः प्रभुः भवति इत्यर्थः। अथ अलजचिता सीता चतुष्टय दिग्द्वारा प्रतिष्ठां प्राप्नोति। सर्वेषु दिक्षु सर्वासु दिक्षु प्रतिष्ठितो भवति। यदप्युक्तं सूत्रकारेण प्रौगुचितं चिन्वीत भ्रातृव्यवानिति विज्ञायते। यावान् अग्निः स अरत्निप्रदेशः द्विस्तावती भूमिं चतुरश्रां कृत्वा पूर्वस्याः करण्याः अर्धाश्रोणीं प्रत्यालिखेत्। तदिदं विधत्ते प्रौगचितं चिन्वीत भ्रातृव्यवान् प्रैव भ्रातृव्यान् नुदते।
प्रौगम् अनोमुखं यथा शकटस्य पश्चाद्भागः विस्तृतः पूर्वभागः सङ्कुचितः तद्वत् एवम् अनन्तरम् उभयतः प्रौगविषयेपि एवं विवृणोति यः कामयेत प्रजातान् भ्रातव्यान् नुदेय प्रतिजनिष्यमाणानपि विमुखे शकटे यथा विमुखे शकटे इति सूत्रकारः उक्तवान् तदिदं विधत्ते उभयतः प्रौगं चिन्वेत प्राक् पश्चाच्च आशकटमुख सदृशम् उभयतः प्रौगं तेन उत्पन्नान् भ्रातव्यान् विनाशयति उत्पत्स्यमानान् अनुत्पत्त्यं उत्पत्स्यमानानाम् उत्पत्तिं प्रतिबध्नाति एवमेव रथचक्रचितं चिन्वित इति सूत्रकारेण उक्तं यावानग्निः सारथ्यप्रदेशः तावतीं भूमिं परिमण्डलां कृत्वा पूर्वं चतुरश्रं कुर्यात् इत्युक्त्वा अत्र परिमण्डलं कुर्यात् विभिन्न आकारेण तत्र चयनं भविष्यति रथचक्रचितं चिन्वित इति विधीयते रथचक्रवत् वर्तुलत्वेन चीयते इति रथचक्रचित् एवं सूत्रकारेण अग्रे द्रोणचितं चिन्वित अन्नकामः इति विज्ञायते तत्र द्वयानि तु खलु द्रोणानि चतुरस्राणि वा परिमण्डलानि वा तत्र याथाकामी यथेष्टम् एकं स्वीकुर्यात् विकल्पः इत्यर्थः तदेतद् विधत्ते द्रोणचितं चिन्वीत अन्नकामः द्रोणे वा अन्नं भ्रियते द्रोणैः धान्यं भरन्ति अतः धान्यस्थानसहितम् अन्नं प्राप्नोति एवं समूह्यं चिन्वीत इत्यत्र समूहन्निव इष्टकाः उपदधाति तत्र महोदयः मध्ये व्यवधानः किञ्चित् क्षमा विधेय यतोहि रिकार्डिङ्ग् भवति यत्र तर्हि भवतां चित्रं किञ्चित् उपरि गच्छति अधुना एवं एवं समीचीनं वदन्तु मया तु न द्रष्टुं शक्यम् अत्र अतः भवद्भिः वक्तव्यं समीचीनम् एवं समूहम् अर्हति इति समूह्य शब्दस्य अर्थः समूह्यं चिन्वीत इत्यस्मात् समूहे समाजे किञ्चित् उत्तमम् अतः समूहे प्रतिष्ठां लभते इत्यर्थः समूह्यं पशुमान् भवति एवं परिजाय्यं चिन्वीत ग्रामकामः इति विज्ञायते मध्यमां स्वयमातृणां प्रदक्षिणम् इष्टकागणैः परिचिनोति परितः चीयन्ते तदिदं विधत्ते परिजाय्यं चिन्वीत अन्तिमे श्मशानचितं चिन्वीत इत्यस्ति यः पितृलोके वृद्धिं प्राप्तुमिच्छति द्वयानि च खलु श्मशानानि चतुरस्राणि परिमण्डलानि च तत्र याथाकामी तत्रापि वर्तुलाकारं वा भवतु चतुरस्राकारं वा समचतुरस्राकारं वा भवतु पितृलोके रुध्यामिति पितृलोके एव रुध्नोति तत्र किञ्चित् कथं भवति इति अस्माकं ज्ञानार्थं रेखामयेन चित्रणेन एतत् ज्ञातुं शक्यते अत्र किमस्ति प्रत्येक अग्निचयने तत्र पञ्चप्रस्ताराः इति भवन्ति प्रस्तारो नाम लेयर्स् इति वदन्ति पूर्वं तत्र सम्पूर्णं यदि शतं यदि सहस्रम् इष्टकाः उपधेयाः तर्हि पञ्चप्रस्तारेषु प्रतिप्रस्तारं 200 इष्टकानाम् उपयोगः क्रियते तर्हि पञ्चसौधमिव पञ्चतलमिव भवति पञ्चप्रस्तारः इति तत्र विषमेषु प्रस्तारेषु एकप्रकारेण इष्टकानां योजनं समसङ्ख्याकेषु अन्यप्रकारेण यतः तेषां सम्यक् संलग्नत्वम् अपेक्षितम् एकरूपमेव सर्वत्र भवति चेत् मध्ये विच्छित्तिः कदाचित् भवितुमर्हति यदा अग्निना औष्ण्यं जायते अतः इष्टकानां सम्यक् संलग्नत्वार्थम् अन्यतर प्रस्तारेषु पूर्वस्मात् भेदः द्वितीये द्वितीयात् भेदः तृतीये तृतीयात् भेदः चतुर्थे तस्मात् भेदः पञ्चमे इति भवति तेन किं भविष्यति एकमेव सरलरेखाकारं कुत्रापि न लभ्यते तेन तत् दृढघटितत्वं भवितुमर्हति इष्टकानां सम्यक् लग्नत्वाय एवं रूपेण तत्र चयनं करणीयं पञ्चप्रस्तारेषु विषमसङ्ख्याकासु एव एकरूपेण समसङ्ख्याकासु तद्भिन्नरूपेण एवं करणेन इष्टकानां सम्यक् संलग्नत्वं साध्यते इत्यपि अस्मात् ज्ञायते एवम् एतत् कुत्रचित् यज्ञतत्त्वप्रकाशः इत्यस्ति तादृशग्रन्थेषु प्रयोगोऽपि विवृतो विद्यते एतद्विषये तत्र गणित अंशाः अपि बहवः सन्ति एतदर्थम् आधुनिकगणितद्वारा यदि पश्यामः किमपि फार्मुला रूपेण अस्माभिः एतत् तत्र निर्मातुं शक्यते डायग्राम् कर्तुं तथैव कृतमस्ति एवं रूपेण एतत् ज्ञानमपि पूर्वजानां बहु समीचीनतया आसीत्
इति अस्मात् ज्ञायते। बहु स्पष्टतया सूक्ष्मांशाः अपि यत्र विवृताः भवन्ति तदर्थं तेषां सकाशे करणानि साधनानि अवश्यं भवेयुः। अपि तु आधुनिकमिव न स्यात्। तैः बहु समीचीनेन मार्गान्तरेण एतदेव साधितम् इत्युक्ते बहोः कालात् पूर्वं परसहस्रादिसंवत्सरेभ्यः पूर्वमपि ईदृशं विज्ञानं बहु विकसितमासीत् इति अभ्यूहितुं शक्यते। एवं रथचक्रचितिः एवं भवति। तत्रापि विभिन्नप्रस्तारेषु समसङ्ख्याकेषु एवं विषमसङ्ख्याकेषु च सर्वत्र सरलरेखात्वेन सर्वेषु प्रस्तारेषु अनुस्यूततया किमपि न स्यात् इष्टकानाम् उपधानम्। अत एव किं भविष्यति किञ्चिदिव तत्र इतः एवं भवति। यदि चतुरङ्गुलात्मकं किञ्चिदस्ति द्व्यङ्गुलं कुत्रचित् वामतः भवति कुत्रचित् द्व्यङ्गुलं दक्षिणतः भवति। एवं रूपेण एकत्रैव सर्वेषां सरलरेखा न लभ्यते। तेन तत्र स्थितिः सम्यक् बहुकालपर्यन्तं तत् तिष्ठति। उष्णत्वेन अग्नेः उष्णेन बाधा न भवति इत्यर्थम् एवमेव चेतव्यम् इति चयनविषये नियमाः उक्ताः सन्ति। तैः एवं ज्ञायते विभिन्न आकार इष्टकानामपि पूर्वं सज्जीकरणीयं अवश्यं भवति। तदनन्तरं तेषां कुत्र कथं योजनम् एवं रूपेण तदर्थं प्रायोगिकविज्ञानं तत्र करकौशलस्य प्राधान्यमस्ति इति कृत्वा शिल्पशास्त्रस्य विनियोगत्वेन श्रौतकार्येषु अग्निचयनेषु तस्य अत्र मानार्थम् अन्यत् किमपि नापेक्षितं। केवलम् एकया रज्ज्वैव एतत् सर्वं क्रियते। शुल्बेनैव एतत् सर्वं क्रियते। तत्र मण्डलाकारो वा भवतु चतुरस्राकारो वा भवतु एकस्मात् अन्यतररूपस्य परिवर्तनमपि केवलं शुल्बेनैव क्रियते। एतत् अद्यापि विज्ञानिनः विस्मयं प्रदर्शयन्ति। बहोः कालात् एवं 5,000 वर्षेभ्यः पूर्वमपि कथम् एतैः ज्ञातमासीत् अस्मत्पूर्वजैः। अतः तेषां सविधे अद्यतन काले एव आधुनिक उपकरणानि नासन्। तेषां ते नेष्टानि इत्यपि ते ज्ञातवन्तः। यतः तत्र द्रव्यस्यापि वैशिष्ट्यं भवति। केन द्रव्येण कार्यं भवेत् इत्युक्ते द्रव्यशुद्ध्यर्थमपि ते केवलं कार्पासमयरज्जुं वा एवं रूपेण यद्वा तत्र दारुमयादि यन्त्राण्येव उपयुक्तवन्तः। श्रुतिर्वक्ति मृण्मयानि वा एतान्यासन् इत्येकं दारुमयानि पात्राणि भवन्ति इति। मृण्मयानि दारुमयान्येव यज्ञे विहितानि भवन्ति। अतः तैरेव कार्यं साधनीयम्। अपि तु बहु समीचीनतया साधितं पूर्वजैः इत्यस्मात् ज्ञायते। एवं रूपेण कूर्मचितिः इत्यपि विद्यते। कूर्माकारेण चयनं भवेदिति। तत्रापि वक्राङ्गकूर्मचितिः समरूपेणापि किञ्चिदस्ति। तत्रापि पञ्चप्रस्ताराः भवन्ति। विषमसङ्ख्याकप्रस्तारेषु एवं रूपेण इष्टकानां योजनं तद्भिन्नप्रकारेण समसङ्ख्याकासु चितिषु भवति। अनेन किं भवति प्रस्तारभेदेन तत्र दार्ढ्यं सम्पाद्यते। प्रस्तारेषु योजनभेदेन इष्टकानां तर्हि विभिन्नप्रकारक इष्टकाः अपेक्षिताः। दक्षिणतः अपेक्षिताः केचन, वामतः अपेक्षिताः केचन। तेषां कृते पूर्वमेव निर्माणं सज्जीकरणम् अपेक्षितम्। तत्र सर्वत्र वास्तुज्ञानं वा भवतु शिल्पज्ञानं वा भवतु एतत् सर्वम् अपेक्षितं भवति। एवं तत्र किञ्चित् यज्ञतत्त्वप्रकाशे एवं दृश्यते अस्माभिः। तैत्तिरीये शाखान्तरेषु च शयनचितिम् अधिकृत्यैव प्रवृत्ताः मन्त्राः ब्राह्मणानि च। सामान्येन औत्सर्गिकं शयनचयनमेव उक्तं विद्यते। शयनचितं चिन्वित सूर्गकामः इत्यविशेषेण उक्तम् इत्यस्मात् एतत् ज्ञायते। सा शयनचितिः आकाशे पक्षौ प्रसार्य डयमानपक्ष्याकृतिः कीयते। तद्वत् अग्नेः चयनं भवति भूमौ। तत्र पञ्चप्रस्ताराः। एकैकस्मिन् प्रस्तारे 100 इष्टकानां। 5 प्रस्तारेषु मिलित्वा 1000 इष्टकाः भवन्ति। स्वरूपम् अस्याः चित्ररूपेण प्रदर्शितं। तत्र विभिन्न आकाराः केचन इदानीं प्रदर्शिताः। एवं सर्वेषाम् अद्य निर्माणं सुकरम् अस्ति आधुनिकसौकर्येण। तथापि तज्ज्ञानं वैदिकानाम् आहिताग्नीनाम् आसीत्। सर्वैः एतद् अनुष्ठीयमानम् आसीदिति तच्च बहु सहस्रसंवत्सरेभ्यः पूर्वमपि इति विस्मयावहम् इति अद्यतनाः अपि जनाः अभ्युपगच्छन्ति। अत्र सर्वेष्वपि प्रस्तारेषु नैकरूप्येण इष्टकानाम् उपधानं। किन्तु प्रथम तृतीय पञ्चमेषु एकरूपतया
द्वितीयचतुर्थयोः अन्यरूपतया तथा सत्येव प्रस्ताराणां परस्परं संलग्नता स्यात् इयम् आहवनीयनिधानार्था चितिः एवमेव गार्हपत्यार्थमपि चितिः सम्पादनीया सापि प्रथमानुष्ठाने पञ्चप्रस्तारैव अनन्तरं परम् इष्टकानां तत्र एकरूपता इष्टकानां भवति तत्र क्लेशो नास्ति तत्र चतुरस्राकारः विद्यते चतुरस्राकारे यद्यपि कोणेषु तत्र परिवर्तनं भविष्यति तस्मात् तत्र सम्यक् स्थितिः आकारेण एव साध्यते दीर्घचतुरस्राकारा च सा न पक्षिरूपा तत्र पक्षिरूपत्वं नेष्टं दीर्घचतुरस्रवद् भवति एवं पञ्चभिः प्रस्तारैः निर्मिता चितिः जानुदघ्नप्रमाणा स्यात् तत्र जानुदघ्नमिति कथं तत्र परिमाणं ज्ञायते 30 अङ्गुलं जानुदघ्नप्रमाणम् इति सूत्रकारेण उक्तमस्ति 30 अङ्गुलं नाम सार्ध द्वि फूट् इति यदा उच्यते अद्यतन एवं रूपेण 30 अङ्गुलं जानुदघ्नप्रमाणं तस्य पञ्चमोंशः इष्टकानाम् उच्छेदः तस्य उच्छेदः नाम हैट् इति भवति तद् हैट् नाम 30 अङ्गुले पञ्चप्रस्ताराः स्युरित्युक्ते प्रत्येकप्रस्तारे पञ्चमोंशः 1/5 इति भवति अतः एवञ्च षडङ्गुल उन्नता एका इष्टका भवति एवं तिर्यक् प्रमाणानि इष्टकाचितः एव तत्तदिष्टका स्वरूपनिकटे उल्लिखितानि एवं सामान्यतः चयनसम्बन्धिनः विषयाः कथिताः एतत् ज्ञातव्यमस्ति बहु अद्यत्वे यद्यपि केनचित् सम्यक् अध्ययनं क्रियते कण्ठस्थीक्रियते मन्त्राणाम् उच्चारणं शक्यते पारायणं शक्यते प्रयोगोऽपि कार्यते अपि तु तदर्थज्ञानं यावता न भवति तत्र अनुभवः विशिष्टः न लब्धुं शक्यते इत्यर्थम् एतेषामपि अपेक्षा तत्र गार्हपत्यचितौ एवं भवति तत्र विषमसङ्ख्याक तत्रापि समसङ्ख्या अपि तु इष्टकानाम् एकरूपता भवति अन्यत्र तावत् इष्टकानामपि रूपे आकारे भेदः भवति विभिन्नस्थानस्य कृते विभिन्न आकार इष्टकानाम् अपेक्षा भवति एवं गार्हपत्यचयने तत्र 1विंशति इष्टकाः अपेक्षिताः तत्र किं भविष्यति मध्ये चतुरस्राकारमस्ति एकं मण्डलं निर्माय तस्य अन्तः एतत् चतुरस्रं यथा स्यात् तथा करणीयं तर्हि अवशिष्टस्थानस्य पूरणार्थं तत्र किञ्चिदिव वक्रादि एकतः वक्रं भवति अन्यतः तद् समं भवति एवं रूपेण इष्टकाः अपेक्षिताः भवन्ति तेषाम् उपधानक्रमश्च अस्मिन् प्रदर्शितं प्रथमं द्वितीयं तृतीयं चतुर्थं पञ्चमं षष्ठं सप्तमम् अष्टमम् अनन्तरं ततः नवमं दशमम् एकादशम् एकत्रैव द्विधा विभज्य अनन्तरं द्वादशं त्रयोदशम् एवं सञ्जातम् एतत्तु चतुरस्राकारं मध्ये स्थितं ततः बहिः यावता एकं परिमण्डलं वर्तुलाकारं पूर्यते तत्र अवशिष्टभागस्य पूरणं 14 15 अत्र 16 17 एवम् 18 19 20 21 इष्टकाभिः एवं चेतव्यं तत्र दिशोऽपि निर्देशः कृतो विद्यते प्राग्दिशि उदग्दिश्येव प्राचीनमुदीचीनं मेध्यम् इत्युच्यते श्रुतौ प्रतीचीनं दक्षिणा अमेध्यम् इति अतः मेध्येष्वेव दिक्षु येषां प्रयोगो भवति अतः तावत् तदर्थमेव कुत आरभ्य कुत्र अवसानम् इत्यत्र मेध्ये दिश्येव तस्य अवसानं स्यात् एतदपि एवं रूपेण तत्र एतदर्थं बहु सूक्ष्मज्ञानम् अपेक्षितम् अतः मेधाविनः शिल्पिनः इत्युच्यते वैदिकानां यजमानानामपि एवम् अत्र अन्योप्यंशः अस्माभिः अवधेयः प्राची उदीची इत्युच्यते चेत् आकाशे दिशः ज्ञानं कथं स्यात् इति एकः प्रश्नः उदेति आकाशस्यैव उपाधिभेदेन पूर्वदक्षिणपश्चिमः इत्यादयः कल्प्यन्ते यथा सूर्यस्य उदयम् आस्तमनं वा अनुसृत्य तदाधारेण कश्चन दिशः निर्देशः भवति अपि तु तस्य ज्ञानं कथं स्यात् तदर्थमपि किञ्चित् तत्र केवलं शुल्बेनैव एतत् साध्यते इति प्रदर्शनार्थम् एवं चिन्तयामः तत्र सोमयागप्रकरणे तैत्तिरीयसंहितायाम् एका आख्यायिका दृश्यते देवा वैदे वेदनमध्ये दिशो न प्राजानन् देवयजनं यत्र यागः अनुष्ठेयः तादृशस्थलस्य स्थानस्य देवयजनम् इति नाम देवाः युज्यन्ते अस्मिन् इति तस्य अधिकरणस्य नाम देवयजनम् इति देवाः देवयजनं निश्चितवन्तः देवयजनम् अध्यवसाय दिशो न प्राजानन् अस्मिन् क्षेत्रे करणीयम् इति तु निश्चितम् अपि तु दिक्परिज्ञानं नासीत् तेषां पूर्वदिक्तः पूर्वादिक् कुत्र भवति
पश्चिमात् अत्र एकं ज्ञायते चेत् अन्यत् ज्ञातुं शक्यते अपि तु तस्य दिक्परिज्ञानस्य अभावात् ते क्लिष्टाः तत्समये एकैकोऽपि अन्यमन्यं पृच्छति अन्योन्यमुपाधावन् त्वया प्रजानाम त्वयेति एकैकोऽपि अन्यं पृच्छते भवान् जानाति वा भवान् वदतु सोऽपि अमुमेव वदति एवं रूपेण कस्यापि ज्ञानं नासीत् दिशः ज्ञानं यदा नासीत् ते तेदित्यागं समध्रियन्त त्वया प्रजानामेति अदितिं भूमेः अधिष्ठात्रीं देवताम् अदितिं देवमातरं ते पृष्टवन्तः सा वरम् अवृणीत सा अब्रवीत् वरं वृणै मत्प्रायणा एव वो यज्ञामधुदयना सन्निधि यदि मया मया दिशः परिज्ञानं भवतां कृते उच्यते तदनन्तरं भवन्तः यागं कृत्वा फलं प्राप्स्यन्ति तत्समये यागे ममापि भागः स्यात् तत्र प्रारम्भे अन्ते च प्रायणम् उदयनम् इति प्रायणं प्रारम्भः उदयनं परिसमाप्तिः मत्प्रायणा एव यज्ञाः स्युः मदुदयना एव असन् भवन्तु इत्यर्थः तर्हि प्रारम्भे अन्ते च अदित्याः कृते होमः क्रियते इत्यर्थः तस्मादादित्यः प्रायणीयः यज्ञानाम् आदित्य उदयनीयः यज्ञेषु प्रथमतया अदित्याः कृते होमः क्रियते अनन्तरम् अवशिष्टानि क्रियन्ते अन्ते अपि आदित्या एव दीयते आदित्यो नाम आदित्याः इदं दित्यदित्यादित्य पत्युत्तरपदान्यः इति पाणिनि आदित्यशब्दः आदित्या इदम् इत्यर्थे अत्र प्रयुक्तः आदित्या एव प्रारम्भे आदित्या एव अन्ते अपि यदा क्रियते तर्हि सा पञ्चधा एतत् ज्ञानं कारितवती पञ्चदेवता यजति पञ्चदिशः तत्र चतस्रो दिशः अनन्तरम् ऊर्ध्वस्थानं मध्यं वा ऊर्ध्वं वा पञ्चमत्वेन गृह्यते तेन पञ्चदिशः दिशां प्रज्ञात्यै कारणम् एवं पञ्चाक्षरा पङ्क्तिः पाङ्क्तो यज्ञः यज्ञमेव अवरुन्धे तत्र प्रथमा आहुतयः पथ्याः स्वस्ति इति नाम दत्तमस्ति श्रुतौ पथ्यागः स्वस्तिमयजन् प्राचीमेव तयादिशं प्राजानन् पथ्यम् इत्यस्य शब्दस्य पथे हितम् इति विवरणं भवति तर्हि आगामिकार्यस्य मार्गदर्शकार्थं यदि पूर्वदिज्ञानं प्रथमं भवति तर्हि तस्य दक्षिणं तस्य वामतः यदस्ति तत् उत्तरं भवति तस्य पृष्ठतः यदस्ति पश्चिमं भवति उपरिष्टाद्वा मध्यं वा सम्यक् ज्ञातुं शक्यते एवं रूपेण दिशः परिज्ञानम् अपेक्षितमासीत् तत् कथञ्चित् साधितम् इत्यपि श्रुतिर्वक्ति अनन्तरम् एतत्तु तैत्तिरीयसंहितायां दृश्यते सोमयागप्रकरणे अन्यच्च तैत्तिरीयब्राह्मणे तत्र नीतिः मया प्रदर्शितं यत् पुण्यं नक्षत्रं तद्भट्कुर्वीतोपव्यूषं यदा वै सूर्य उदेति अथ नक्षत्रं नैति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावति कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते एवं हवै यज्ञेषु च शतद्युम्नं च मात्स्यो निरवसाययाञ्चकार इतिर्वक्ति अन्हि नक्षत्राणां दर्शनं न भवति सूर्य तेजसा अभिभूतत्वात् तर्हि नक्षत्राणां दर्शनेनापि दिग्ज्ञानं भवितुम् अर्हति अपि तु रात्रावेव सेत्स्यते अन्हि न सेत्स्यति इत्यर्थं तदर्थमपि कञ्चित् विधिं श्रुतिः वक्ति एवं रूपेण भवान् यदि कञ्चित् शङ्कुं स्थापयति अनन्तरं तस्मात् सूर्यरश्मिः उदयकाले कुत्र पतति अनन्तरं यावत्पर्यन्तं तस्य नक्षत्रस्य गणनार्थं नक्षत्रस्य कालगणनार्थं तत्र ज्योतिष अपेक्षा विद्यते अत्र कल्पसूत्रेषु ज्योतिषस्यापि बहुधा तत्र उपयोगः अपेक्षितो दृश्यते अतः वेदाङ्गेषु परस्परं पूरकत्वम् अस्ति परस्पर उपकारकत्वम् अस्ति परस्परसापेक्षत्वमपि दृश्यते अतः अस्मिन् स्थाने ज्योतिषस्यापि वेदाङ्गज्योतिषस्यापि विनियोगः दृश्यते एतत् गतमासद्वयात् पूर्वम् अत्र बेङ्गळूरुनगरे एव आरण्यय्यङ्गार् इति महाभागः कश्चित् अस्ति जैन् यूनिवर्सिटि मध्ये बहु समीचीनतया तेन परिशोधनादिकं क्रियते वैदिकवाङ्मये अपि तु आधुनिकक्रमेण तेन बहु एवं रूपान् विषयान् सः उद्घाटयति मन्त्रे यदुक्तं तस्य कथम् अस्माभिः प्रायोगिकरूपेण ज्ञानं साधयितुं शक्यम् इति तेनापि एतदुपयुज्य तत्र प्रदर्शितमासीत् कथम् अस्माभिः दिग्ज्ञानं भवितुमर्हति समयज्ञानं भवितुमर्हति एवं रूपेण काल अवयवानामपि तद्विषयेपि अग्रे वक्ष्यामः एवं रूपेण श्रुतौ बहु उच्चस्तरीयं विज्ञानं निहितमस्ति साक्षात् अस्माकं
चक्षुर्विषयं झटिति न भवति। तदर्थं बहु साधनम् अपेक्षते। एवं बहु श्रद्धया तपसा चामृषयो मन्त्रगतो मनीषिणः अन्वयिच्छन् देवास्तपसा श्रमेण तां देवीं वाचकं हविषा यजामहे इति श्रुतिरेव वक्ति। अतः तादृश परिश्रमः यदा स्वीक्रियते तर्हि श्रुत्यर्थः गोचरो भवति, अनुभवगम्यो भवति। अत्र पश्यामः अस्मिन् चित्रे एतदर्थम् एवं प्रदर्शितं। तत्र मध्ये यदत्र दृश्यते द्वादशाङ्गुल उच्छ्राययुक्तं कञ्चित् दारुमयं शङ्कुं भूमौ निदध्यात्। तर्हि तस्य द्वादशाङ्गुल आयाम शङ्कुनिधानात् तस्य अग्रमपि तीक्ष्णं क्रियेत। तर्हि तीक्ष्णाग्रम् अग्रम् उपरि स्यात्। तद्वद् यदा अस्माभिः भूमौ निधानं भवति, शङ्कुनिधानं यदा क्रियते, शङ्कोः आयामः उच्छ्रायः द्वादशाङ्गुलम् अस्ति। तर्हि विभिन्नसमयेषु दिने एकं पूर्वाह्णे स्यात्, एकम् अपराह्णे स्यात्। तर्हि अनयोः द्विवारं सूर्यरश्मिः तत्र पतन् तस्य छायां कियत्पर्यन्तं प्रसारयति इति अस्माभिः एतत्तु चक्षुषा द्रष्टुं शक्यते। एवं प्रयोगः क्रियेत। अत्र सूर्यगतिः एवं रूपेण किञ्चित् रेखया प्रदर्शितमस्ति। यदा सूर्यः आकाशे प्रवर्धमानो दृश्यते सः उदयात् अस्तमयपर्यन्तं गच्छति। तत्र सूर्यमण्डलं कुत्र अस्ति इति दृष्ट्वा तस्य इदानीं तु शङ्कुः निहितो विद्यते। शङ्कोरुपरि सूर्यरश्मिः यदा पतति तस्य छाया भविष्यति भूमौ। तत्र छाया इदानीं चिन्तयामः, दशवादने प्रातः 10वादने सूर्यरश्मिः तस्य उपरि यदा पतति शङ्कोरुपरि, तर्हि तस्य छाया कुत्र अस्ति इति एकं वयं तत्समये तस्य नोट् कुर्मः, कुत्र अस्ति इति ज्ञात्वा कुत्रचित् स्थानं तत्र लक्षयामः। भूमौ किञ्चित् अङ्कनं क्रियते, अस्मिन् स्थाने 10वादने आसीत्। अनन्तरं मध्याह्ने तत्र मध्याह्नसमयस्य उभयतोपि यदि अस्माभिः एवं रूपेण दृग्गणितं क्रियते, तेन दृग्गणितेन किं भवति, दिग्ज्ञानं समीचीनतया भवितुमर्हति। तत्र मध्याह्ने यदा 2वादनं तत्र उभयतोपि समानमेव अन्तरं यदा दीयते, 12वादने मध्याह्नमिति चिन्तयामः, तत्समये 2 घण्टाः पूर्वं 2 घण्टाः अनन्तरं च अस्माभिः केवलम् एतदेव तत्र शङ्कुरस्ति, शङ्कोरुपरि सूर्यरश्मिः पतति, तस्य छाया तु भूमौ दृश्यते, किन्तु छायायां परिवर्तनं भवति। तर्हि तत्र छाया 10वादने कुत्र आसीत् इति एकः बिन्दुः तत्र अस्माभिः अङ्क्यते, अङ्कनं किञ्चित् क्रियते। अनन्तरं 2वादने कुत्र अस्ति इति द्वितीयोपि बिन्दुः अस्माभिः स्वीक्रियते। अनयोः बिन्दोः एकः यदि सरलरेखा तयोः द्वारा गच्छन् यदि अस्माभिः लिख्यते स एव पूर्वपश्चिमयोजकः। तस्य पृष्ठ्या इति शब्दः सूत्रेषु दृश्यते, श्रुतावपि प्रयुज्यते। गार्हपत्यचयनार्थं पूर्वपश्चिमदिशोः अवगतिः अपेक्षिता। तस्य पूर्वपश्चिमयोजकरेखायाः पृष्ठ्या इति नाम भवति, मध्यस्थः भवति। तत्र एतदर्थम् अत्र पश्यामश्चेत् शङ्क्वग्रनिक्षिप्तशुल्बेन समभूमौ मण्डलांशः लिख्यते। एकम् आर्क् इति वदामः। तत्र मण्डलाकारस्य पूर्णत्वं नास्ति, केवलम् अस्माकं यावदिष्टं तत्र यत्र छाया पतति इति पूर्वं दृष्ट्वा तस्य परितः यावद् अपेक्षितं तावदेव, प्रायः 12 यत् अस्ति चेत् तस्य 2वारं वा 3वारं वा तावत्पर्यन्तम् एका रेखा अस्माभिः तेन शङ्कुः तदुपरि शङ्कुरस्ति, रज्जुस्तावत् शुल्बं तावत् तस्य उपरि एकं किञ्चिदपि पिन् रूपेण किञ्चित् तस्य सूचीरूपेण किञ्चित् तस्मिन् स्थाप्यते। तर्हि तस्य मुक्तम् अग्रं यदस्ति शुल्बस्य तस्मात् वयं भूमौ एकम् आर्क् लिखामः। तत्र मण्डलांशः भविष्यति। तत्र शङ्क्वग्रनिक्षिप्तशुल्बेन समभूमौ मण्डलांशः लिख्यते। एतत्तु द्वेधा भवति। पूर्वबिन्दुः एकतः अस्ति, तत्र दिशोपि परिवर्तनं भवति। कुत्रचित् सूर्य उदयादारभ्य मध्याह्नपर्यन्तम् एकस्यां दिशि तत्र ह्रासः दृश्यते, पुनः अन्यस्यां दिशि तावत् वृद्धिः दृश्यते। तत्र उभयत्रापि शङ्क्वग्रनिक्षिप्तेन एकेन शुल्बेन रज्जुना भूमौ तावत् मण्डलांशः लिख्यते।
तयोः तत्र संभेदः संसर्गः भवति कुत्रचित्। अत्र पूर्वबिन्दुः पश्चिमबिन्दुः इति अस्मात् ज्ञातुं शक्यते। अस्मिन् स्थाने पश्चिमदिक्के ज्ञातुं शक्यते, अस्मिन् स्थाने पूर्वदिगस्ति इति ज्ञातुं शक्यते। अनयोः योजनेन एका सरलरेखा निक्षेपेण अस्माभिः एतत् ज्ञातुं शक्यते। तत्र शङ्कुग्रच्छाया अपराह्णे अत्र मण्डलांशं संसृजति, शङ्कुग्रच्छाया पूर्वाह्णे अत्र मण्डलांशं संसृजति। अनयोर्मध्ये किञ्चित् अन्तरं भवति। तत्र तद्द्वारा एका रेखा यदि अस्माभिः लिख्यते तर्हि तत् प्रदर्शयति। पूर्वाह्णे पूर्वाह्णे छाया यत्र पतति तस्मात् अपराह्णे यद्भवति तयोः मध्ये या रेखा अस्ति सा पश्चिमदिशं पूर्वदिशं च प्रदर्शयति। एवं रूपेण अद्यापि एतत् जामिट्रि मध्ये सामान्येन तृतीयचतुर्थकक्षा छात्रोऽपि अद्य प्रायः कर्तुं शक्नोति। किन्तु एवं रूपेण ईदृश उपकरणैः तन्न कार्यं, केवलं तत्र दारुमयम् इष्यते, अनन्तरं शङ्कुः सुलभमेव इष्यते। किन्तु तस्मादपि तत्र बहु सूक्ष्मतया यद्यपि अक्युरसि इति यदि पश्यामः किमपि इतः अतः इतः वा वामतो वा दक्षिणतो वा न गच्छति, साक्षात् अत्रैव दिशः पृष्ठा भवति, रेखा भवति इति ज्ञातुं शक्यम्। अत्र यद्यपि अस्माभिः मन्त्राणां पठनं क्रियते, पारायणं क्रियते, तत्र किं निहितं तस्य कुत्र उपयोगः, तेन किमस्माभिः साध्यते। अन्यनिरपेक्षं केवलं सामान्यलभ्यानि वस्तून्येव उपयुज्य, अन्यच्च तदर्थं किञ्चित् बहुविद्याभ्यास उपाध्यादिकं नापेक्षितं। सामान्येनापि जनेन पामरेणापि एतद् बहु सुलभतया कर्तुं शक्यम् इत्येव बहोः कालात् पूर्वं महर्षिभिः एवं निर्दिष्टमस्ति इत्येतत्तु ज्ञेयः अंशः भवति। एवं रूपेण सर्वत्र अस्माभिः तत्र प्रायोगिकज्ञानविषये अवधानम् अवश्यं दृष्टिः देया इति अस्मात् ज्ञायते। एवं रूपेण अग्रे कालस्य परिमाणार्थमपि कालविषये तत्र इतोपि क्लेशो भवति। यद्यपि स्थानस्य दिशः केनचित् प्रकारेण अस्माभिः इदानीं दृष्टं, यदि कालस्य कृते ज्ञानं स्यात् तर्हि ज्योतिषे एव एतदुक्तं। ज्योतिरधीनं तत् ज्योतिस्सम्बन्धी ज्योतिषं भवति। ज्योतिर्नाम सूर्यः ज्योतिः, चन्द्रमाः ज्योतिः, अग्निर्ज्योतिः, एवं नक्षत्राणि ज्योतिंषि, एवं रूपेण विद्युदपि ज्योतिः इत्युच्यते। एवं पञ्चधा ज्योतिषः सन्ति इति श्रुतौ उच्यते। न तत्र सूर्यो भाति न चन्द्रतारकं नेवा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इति उपनिषद्वक्ति। अतः ज्योतिषज्ञानमपि बहु विकसितमासीत्, बहु उन्नतस्तरे आसीत् प्राचीनकाले। श्रौतक्रियासु सूत्रेषु एतद् दृश्यते। एतदर्थम् अग्रे किञ्चित् चयनविषये अन्यादृश चयनानि इदानीं पश्यामः। तत्तावत् सोमादि यागार्थं कृते तत्र 1000 द्विसहस्रं 3000 इति संख्यासु आसीत्। इदानीं तु क्षुद्रचितयः भवन्ति। उपशतमेव अत्र इष्टकानाम् अपेक्षा भवति। येषां काठकशाखायाम् उक्तत्वमस्ति, अपि तु तैत्तिरीयब्राह्मणे इदानीं प्रश्नत्रयं योजितमस्ति काठकभागः इति। यद्यपि ब्राह्मणेपि एव अन्तर्भावः अद्य दृश्यते। तत्र भट्टभास्करभाष्ये एवं तेन पूर्वम् उक्तम्। एवम् अश्वमेधान्तानि तित्तिरिप्रोक्तानि काण्डानि व्याख्यातानि, अथ काठकाग्निकाण्डानि 8। सावित्र नाचिकेत अङ्गे एकमात्रवर्णः, चातुर्होत्र वैश्वसज आरुणकेतुकानि 5 चित्यानि, दिवश्येनयः अपाघाश्च इष्टयः, स्वाध्यायब्राह्मणम् 8मम् इति। तत्र विभिन्नप्रश्नेषु कुत्र किं प्रतिपाद्यते इति विषये भाष्यकारैः तत्र विवरणं दीयते। तत्र चयनार्थकं यद्यदिष्टं तत्र गणितादिकम् अस्ति, तत्र एवं शिल्पादिकं विद्यते, वास्तुवादिकं विद्यते। तत्सर्वम् अत्र किञ्चित् अस्माभिः दृश्यते। तेन किं भवति, तस्मात् साङ्गवधीत्येव ब्रह्मलोके महीयते इति मया पूर्वम् उक्तं, पाणिनिना शिक्षायाम् उक्तमस्ति। साङ्गवेदाध्यायी कश्चिदस्ति चेत् तर्हि तस्य मन्त्राः ज्ञायन्ते, तेषां पाठः पारायणं कर्तुं शक्यं, तेषाम् अर्थज्ञानमपि यदा भवति तर्हि तस्मात् सः योऽर्थज्ञयेत् सकलं भद्रमश्नुते नाकमेति
यस्तन्न वेद किं ऋचा करिष्यति इत्यपि श्रुतिः वक्ति। अतः अर्थज्ञानस्य प्राशस्त्यं दृश्यते। तत्रापि यथा पूर्वमेव मया उक्तं षडङ्गेषु मध्ये वेदस्य षडङ्गानि इति प्रसिद्धं। तत्र छन्दसा एवं शिक्षया च वेदाङ्गाभ्यां स्वरूपस्य वर्णस्य रक्षणं भवति। व्याकरणेन निरुक्तेन च अर्थतः वेदानां रक्षणं भवति। ज्योतिषेण कल्पेन च प्रयोगेन रक्षणं भवति। वैदिकोक्तांशानां विधीनां प्रयोगे विनियोगे तेषाम् उपकारातिशयः दृश्यते। एवं रूपेण अत्र अस्माभिः अर्थज्ञाने वर्णानां स्वरूपज्ञानं लक्षणग्रन्थादिभिः भवति। अङ्गानां ज्ञानं षडङ्ग तत्तच्छास्त्र अध्ययनेन भवति। एवं रूपेण प्रयोगस्य कृतेपि कल्पशास्त्रे कल्पसूत्रेषु ज्योतिषमपि अन्तर्भाव्यैव विधयः विव्रियन्ते। प्रयोग विवरणं तत्र लभ्यते अस्माकं। तत्रोक्त काठकचयने विषयेपि कश्चन विशेषः दृश्यते। अत्र कालसम्बन्धित्वं विशेषः। अश्वमेधान्तानि तैत्तिरीयाणि तित्तिरिप्रोक्तानि, अनन्तरं काठकाग्ने काण्डानि इति काण्डानुक्रमणिका इति काचित् विद्यते तैत्तिरीयशाखायां। तत्र एतदुक्तमस्ति। तद् आधारेण भट्टभास्करेण रायणेनापि तदेव आधारत्वेन स्वीकृत्य विवृतमस्ति। एवं तेषु मध्ये तत्र चित्त्यानां हविवाट् काण्डऋषिः, अग्निः काण्डऋषिः, आरुणकेतुकस्य तु अरुणः, इष्टिकाण्डयोः विश्वे देवाः, स्वाध्यायविधेः ब्रह्मा स्वयंभुवो ब्रह्मा ऋषिः इति एकैकस्य काण्डस्य ऋषिरपि निर्दिष्टः। तत्र सावित्र अग्निमन्त्राः, संज्ञानम् इत्यादयः। तत्र एवमस्ति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानते इत्यारभ्य बहुषु अनुवाकेषु कालस्य विधानं भवति तत्र। तदर्थं तत्र अयं प्रयोगः इत्येषः वक्ति। उत्तमाङ्गुलिपर्व प्रमाणः 85% हिरण्येष्टकाः शर्कराः वा अभ्यक्ताः, चतस्रः स्वयमातृण्णाः अपरिमिताः लोकं प्रणाश्च उपकल्प्य उत्तरवेदिदेशस्य मध्ये शङ्कुं निहत्य सर्वतः परिमण्डलं रथचक्रमात्रं सावित्रं परिलिख्य लेखायाः अभ्यन्तरं नवपरिमण्डलाः लेखाः लिखित्वा नवम्यां बाह्यायां लेखायां 15 पूर्वपक्षस्य अहानि उपदधाति। अहरिष्टकाः इत्यर्थः। संज्ञानादयश्च एताः अह्नाम् आख्याः ब्राह्मणं च एतावनुवाकौ पूर्वपक्षस्य अहोरात्राणां नामधेयानि इति। तत्र प्रत्येकदिनस्य शुक्लपक्षे कृष्णपक्षे च दिनस्य कश्चन किञ्चित् नामधेयमस्ति, रात्रेः किञ्चित् नामधेयमस्ति। एवम् एकैक अह्नः एवं रात्रेश्च विभागः पुनः मुहूर्तरूपेण क्रियते। तेषां च नामानि भिन्नानि, शुक्लपक्षे कृष्णपक्षे च भिन्नानि, अह्नि रात्रौ च भिन्नानि। तेषु च पुनः मुहूर्तानां मुहूर्ताः सर्वं 15 अंशत्वेन तत्र क्रियते। एकस्य मासस्य 30 रात्रयः 30 अहानि, एवं रूपेण संवत्सरस्य 6,300 दिनानि भवन्ति। तत्र दिनानि रात्रयश्च भवन्ति। तेषां प्रत्येकैकस्य विशिष्टत्वेन नामधेयं तत्र उच्यते। तेषां कृते चयनम् इति। तेन दिनेन अभेदम् उपचर्य इष्टकाः एव उच्यन्ते। तत्र सर्वत्र येषां भिन्नवाक्यत्वात् साकाङ्क्षत्वात् उपधानमन्त्राणाम् अन्ते भूरग्निञ्च पृथिवीञ्च माञ्च इत्यनुवाके उक्तमस्ति। तया देवतयाङ्गिरस्वध्रुवासीद इत्येतत् सर्वत्र योज्यते इति। एवम् अत्र यदि पश्यामः तेषाम् अन्तरालेषु एतेषाम् अन्नां 15 मुहूर्तान् उपदधाति। चित्रकेतुर्दाता प्रदाता इत्यादि। अनन्तरं तत्र तिस्रः तत्र परिमण्डलाकाराः लेखाः लिख्यन्ते। बाह्ये मध्यस्थे अनन्तरम् अन्ते स्थितं तेषाम् एवं रूपेण प्रथमं त्रयः भवन्ति, तिस्रः रेखाः भवन्ति। एवम् अग्रे गत्वा 9 तत्र मण्डलानि अपेक्षितानि भवन्ति। तेषां कृते एवं मन्त्रः विद्यते। मन्त्रे यदुक्तं तत् कस्य किं विशेषः इति ज्ञातुम् अह्नां 15 मुहूर्तान् उपदधाति। दिवसे सूर्योदयात् सूर्यास्तमयपर्यन्तं 15 विभक्तस्य एकैकमुहूर्तस्य 48 मिनिट्स् इति भवति। 48 निमेषाः इति अद्यतन प्रक्रियायां वक्तुं शक्यते। तत्र 12 घण्टात्मके
पञ्चदशधा विभक्ते एकैकस्य तत्र एवम् 48 निमेषाः इति भवति तत्तु मुहूर्तम् इत्युच्यते एवं रूपेण नाडिकाद्वयं घटिकाद्वयम् एकः मुहूर्तः इत्यर्थः तेषां ज्ञानार्थमेव अत्र बहु वैशिष्ट्यं विद्यते इति पश्यामः एवं रूपेण आभ्यन्तरायां लेखायां पञ्चदशपूर्वपक्षस्य रात्रिः उपदधाति इदानीम् अन्नां मुहूर्तानां नामानि भिन्नानि रात्रेः मुहूर्तानां नामानि भिन्नानि तत्र च पूर्वं शुक्लपक्षस्य अन्नां रात्रीणां च प्रदर्श्यते अनन्तरं कृष्णपक्षस्यापि अन्नां रात्रीणां च मुहूर्तानां नामानि एवं तासाम् अन्तरालेषु एतासां रात्रीणां पञ्चदशमुहूर्तान् उपदधाति अथ अन्तरस्यां पञ्चदश अपरपक्षस्य अहानि कृष्णपक्षस्य दिवसनामानि अनन्तरं तेषाम् अन्तरालेषु एतेषाम् अन्नां पञ्चदशमुहूर्तान् उपदधाति सविता इति सवितादि सविता प्रसविताद अथ अन्तरस्यां पञ्चदश अपरपक्षस्य रात्रिः उपदधाति सुतासुन्वती प्रसुता इत्यादि अथ तासाम् अन्तरालेषु एतासां रात्रीणां पञ्चदशमुहूर्तान् उपदधाति अभिशास्तानुमन्तानन्दः इत्यादि अथ अन्तरस्यां द्वादशपूर्वपक्षान् उपदधाति प्रत्येकमासे स्थितस्य शुक्लपक्षस्य नामानि भिन्नानि प्रत्येकमासगत कृष्णपक्षाणामपि नामानि भिन्नानि तेषां कृतेपि मन्त्राः सन्ति ते तत्र चयने उपयुज्यन्ते एतत् ज्ञानमपि स्यात् तेषां कुत्र कथं प्रदर्शनम् इत्यपि अस्मात् एतत् ज्ञायते किन्तु तत् कथं प्रयोगे अस्माभिः उपयोक्तव्यं कश्चित् पारायणं करोति अपि तु यदि मनसि प्रयोगज्ञानमस्ति मनस्येव तस्य तादृश अनुभवः भवितुमर्हति यं यं कर्तुमधीते तेन तेन श्रेष्ठं भवति यागं कुर्वाणस्य यत् फलं तत् सम्यक् ज्ञातुश्च तदेव फलम् इति एवं वेद इत्यादि श्रुतिर्वक्ति अपि तु केवलं मन्त्रज्ञानं नास्ति अर्थज्ञानं प्रयोगज्ञानं च तदत्र पश्यामः एवं रूपेण अन्तरस्यां द्वादश अपरपक्षान् उपदधाति अन्तरस्यां त्रयोदश मासनामानि तत्र मासेषु मध्ये अस्ति त्रयोदशो मास इत्याहुः इति श्रुतिर्वक्ति त्रयोदशोऽपि मासः तत्र संसर्पः अंहस्पतिः इति नाम्ना तत्र वर्षत्रयं यावत् यदि कश्चित् पश्यति तत्र भेदं सर्वं तत्र योजयित्वा एकः अधिकः मासः भवति इत्यपि पश्यामः तत्र नामानि त्रयोदश उक्तानि तत्र अरुणो ऋणजाः इत्यारभ्य अनन्तरं तस्य मध्ये पूर्णार्थम् इष्टकानां तत्र अत्र इष्टकाः इति नोच्यन्ते ते केवलम् इष्टकाः शब्देन यद्यपि उच्यन्ते ते क्षुद्रपाषाणकल्पाः एव भवन्ति तैरेव अत्र चयनं भवति अन्तरस्यां पञ्चदशमुहूर्तान् उपदधाति मुहूर्तानां मुहूर्ताः इति श्रुतिर्वदति एकमुहूर्तस्य 48 निमेषात्मकत्वं तस्य पञ्चदशभागः इत्युक्ते 3.2 निमेषः इति भवति किञ्चिन्न्यून सपाद 3 निमेषत्रयं मुहूर्तम् इत्यस्ति तस्यापि नामानि दत्तानि सन्ति तदपि तत्र योजनीयम् एवम् अनन्तरं षड् यज्ञक्रतून् उपदधाति अग्निष्टोम उक्षोग्निर्तु इत्यादि अग्न्यादित्रयरूपेण क्रतुत्रयरूपेण च इष्टकाः स्तूयन्ते अग्न्यादयः एव ऋतवः तापवत्तया वृष्टिमत्तया हिमवत्तया च तस्मात् तादृशान् ऋतून् उपदधाति इत्युक्तं भवति अथ नाभ्यां 4 संवत्सरनामानि उपदधाति प्रजापतिसंवत्सरो महान्कः इति एवं चातुर्होत्र अग्निकाण्ड इति भवति अनन्तरं वैश्वसिज अग्निकाण्डम् इत्यस्ति एकैकमपि किञ्चित् विवृणोमि पुनः अत्र आगच्छामि एवमस्ति एकैकस्य यदि चित्ररूपेण प्रदर्शनं भवति तर्हि जनानां यत्किञ्चित् अस्माभिः रुच्यते यत्किञ्चित् पारायणरूपेण क्रियते तस्य कोऽर्थः इति मनसि कल्पना भवितुं शक्यते अत्र पश्यन्तु नवपरिमण्डलानि इत्युक्ते एवं रूपेण भवेयुः भूमावेव किञ्चित् रेखारूपेण भवति तत्र येषां तत्र पाषाणानां निधानं भविष्यति तत्र इष्टकोपधानम् इति वदामः काटकचयने सावित्रचयनम् एवं भवति तत्र यदि पश्यामः आहत्य 85 इष्टकाः अस्मिन् सावित्रचयने उपयुज्यन्ते तेषां संख्या अत्र प्रदर्शिता तदर्थं मन्त्राः अनन्तरम् एकं कोष्टकरूपेण एते प्रदर्शिताः सन्ति अस्माभिः अत्र टेबल् 1 2 3 4 इत्यादि भवति 1 2 3 4 5 6 इति एकं तावत् अन्नः एकं रात्रेः एकं शुक्लपक्षस्य एकं कृष्णपक्षस्य एवं रूपेण विभज्य ज्ञातुं सौकर्यं भविष्यति एवं रूपेण तत्र कुत्रचित्
अत्रैव मन्त्रः दीयते यतः केवलं त्रय एव सन्ति अग्नि ऋतुः सूर्य ऋतुः चन्द्रमा ऋतुः इत्युक्तं त्रय एव सन्ति एवं यज्ञेषु मध्ये षडेव अग्निष्टोम उक्थोतिरात्रोद्युरात्रश्च तु रात्रः इत्युक्तमस्ति अपि तु अवशिष्टानां यत्र पञ्चदश भवति 12 त्रयोदश इत्यादि तदर्थं कोष्टकरूपेण टेबल् रूपेण एतत् प्रदर्श्यते अत्र दिग्ज्ञानमपेक्षितं कालज्ञानमपेक्षितं टाइम स्पेस इति सामान्येन अद्यत्वे आधुनिकविज्ञाने बहु प्रधानत्वेन यदुच्यते तत्सर्वम् अनायासेन सर्वैरपि न केवलं विज्ञानिभिः ज्ञातृभिः सामान्यजनैरपि पामरैरपि बहु समीचीनतया कृतमासीत् बहोः कालात् एतत् अनुवृत्तमासीत् अपि तु मध्ये कथञ्चित् किञ्चित् आक्रमणादिभिर्वा अन्यकारणेन वा एषा पद्धतिः अद्यत्वे तादृशी न दृश्यते नष्टप्राया दृश्यते अपि तु तस्याः पुनरुत्थानं शक्यते केवलं ज्ञानेनैव एतत् साधनीयं तदर्थमेव भारतीयज्ञानपरम्परा इष्यते अस्माभिः अत्र यदि अस्माभिः विभिन्नवर्णेन एतत् प्रदर्श्यते ज्ञानस्य सौकर्यार्थम् अत्र 1 2 3 4 इति ये लिखितानि पूर्वं तत्र दिनानां नामानि तेषां कृते एकैकं मन्त्रम् उक्त्वा एकैकाम् इष्टकां तत्र निदध्यात् अनन्तरं तयोरन्तराळे ये द्वयोः अन्तराळे तेषां मुहूर्तानां नामानि तत्र निधेयानि भवन्ति अतः तत्र इंग्लिश मध्ये रोमन् लिप्यां 1 इत्यपि प्रदर्श्यते नागर्यां 1 इत्यपि प्रदर्श्यते एतद् द्वितीयमपि भिन्नमेव एतत् एका सरणिरागच्छति एकस्मादारभ्य पञ्चदशपर्यन्तम् अस्मिन्नपि तथा भवति अतः एकपरिमण्डले 30 योजनं तत्र सञ्जायते एवं रूपेण तेषाम् आहत्य संख्या यदित्यपि प्रदर्शयितुं सौकर्यं भविष्यति मध्ये ततस्तः स्वयमात्रण्णाः इत्यस्ति तत्तु किञ्चित् रूपान्तरेण प्रदर्शितं तत्र प्रत्येकैकस्य कृते विवरणम् एवं टेबल् रूपेण एकं डयाग्राम् चित्ररूपेण यदि ज्ञायते तर्हि मन्त्रपारायणकाले यदुच्यते तस्य एष एव अर्थः अस्माभिः इदानीम् एतदुच्यते इति ज्ञातुं सौकर्यम् एतत्तु लिखितमस्ति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानते संकल्पमानं प्रकल्पमानम् उपकल्पमानम् उपक्लुप्तं क्लुप्तं श्रेयोवसी आयत्सम्भूतं भूतम् इति पूर्वपक्षस्य शुक्लपक्षस्य अह्नां दिवसानां नामानि एतानि तस्य कोऽर्थः इति तदर्थम् अस्माभिः भाष्यात् उद्धृत्य तेनैव साकम् एतदपि योजितमस्ति संज्ञानं नाम आद्यम् अहः पूर्वपक्षस्य संगतं ज्ञायते अमावास्या कार्यम् इष्ट्यादि इदानीम् अमावास्या समाप्ता इष्टिः प्रतिपदि कार्या भवति तस्य संगतं ज्ञानम् अस्मिन् दिने भवति इति कृत्वा अस्य दिनस्य संज्ञानम् इति नाम एवं रूपेण विज्ञानम् एवं रूपेण प्रज्ञानं जानते इत्यादि एकैकस्य कृते तस्य कारणसहितम् अर्थविज्ञानं यावता भवति तावतैव अर्थसिद्धिः फलसिद्धिः भवति एवं रूपेण असाङ्गमधीत्येव ब्रह्मलोके महीयते इति भगवान् पाणिनिः उक्तवान् एकैकस्यापि पठनं शक्यते अपि तु एकत्रीकरणम् अपेक्षितं योजनम् अपेक्षितं प्रदर्शनम् अपेक्षितम् एतदेव अत्र मया वक्तुम् इष्यते अस्यां व्याख्यानमालायां ये केचित् वैदिकसाहित्यं जानन्ति ते अवश्यं तस्य अर्थं जानन्तु प्रयोगं जानन्तु फलमपि जानन्तु प्रयोजनं जानन्तु तेन किं भविष्यति अध्येतॄणां प्रति गौरवम् अवश्यं प्रदर्शयिष्यते यावता शक्तिरस्ति अतः तत् सत्त्वसाधनायैव ईदृशः प्रयोगः अपेक्षितः बहु श्रमसाध्यः इत्यत्र सन्देहो नास्ति कालस्य वैगुण्यात् तथापि तत्र प्रयत्नस्तु विधेयः यदा विधीयते प्रयत्नः तर्हि अवश्यं तत्र फलसिद्धिः भविष्यति एवं पूर्वपक्ष अहर्मुहूर्ताः शुक्लपक्षस्य दिवसस्य पञ्चदशमुहूर्तानां नामानि चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्रस्तपन्नभितपन् रोचनो रोचमानश्चोभनश्चोभमानः कल्याणः एते पूर्वपक्षस्य अह्नः मुहूर्तानां नामधेयानि मुहूर्तो नाम पूर्वमुक्तं अष्टचत्वारिंशत् निमेषात्मकः कालः एकैकं तत्र क्रमशः आगच्छति आनुपूर्व्य आगच्छति प्रथममुहूर्तः सूर्योदयादिः चित्रः प्रथमः तत् चायनीयः जपहोमादिकालत्वात्
सूर्योदयकाले उपस्थानं करणीयं भवति सूर्यस्य अनन्तरं जपादिकं विहितमस्ति अतः अनन्तरं केतुः कर्तव्यानां केतनकालं ख्यापकम् एवं प्रभान् उदयरागव्यपगमेन उदयकाले किञ्चिदिव रक्तः वर्णः दृश्यते सूर्यस्य तदपैति यावता तदपैति तत्र प्रभान् तत्र श्वेतमयः धवलः प्रकाशः दृश्यते तत्र रक्तिमा अपगच्छति इति एवं रूपेण एकैकस्यापि आभान् ईषदुष्णत्वात् सर्वतः भानाद्वा आभान् इत्यादिकं तत्र विवरणमपि दत्तं विद्यते एवं रूपेण अर्थज्ञानेन सह प्रयोगज्ञानमपि यदा भवति तर्हि मन्त्राणां पूर्णं फलं लब्धुं शक्यते एवं पूर्वपक्षरात्रयः इदानीं पूर्वपक्ष अह्नां सञ्जातम् अह्नां नामानि अहस्सु मुहूर्तानां नामानि एवं पूर्वपक्षस्य रात्रीणां नामानि दर्शा दृष्टा दर्शता विश्वरूपा सुदर्शना आप्यायमाना आप्यायमाना आप्याया सूनुतेरा आपूर्यमाणा पूर्यमाणा पूरयन्ति पूर्णा पौर्णमासी यत्पर्यन्तं प्रथमातः प्रारभ्य पौर्णमीपर्यन्तम् एकैकस्याः रात्रेः तत्र रात्रीणां नामानि स्त्रीलिङ्गे भवन्ति अह्नां नामानि तत्र नपुंसके भवन्ति एवं रूपेण संज्ञानं विज्ञानम् इत्यादयः नपुंसकलिङ्गगताः एतानि तावत् स्त्रीलिङ्गगताः रात्रिवाचकत्वात् एवं रूपेण एकैकस्यापि अर्थोऽपि तत्र तेनैव साकं योजितः एवं करणीयं भवति एवं तत्र पूर्वपक्षरात्रीणां मुहूर्तनामानि दाता प्रदातानन्दो मोदः प्रमोदः आवेशयन् निवेशयन् संवेदनसगं शान्तः शान्तः आभवन् प्रभवन् सम्भवन् सम्भूतो भूतः पञ्चदश मुहूर्ताः रात्रौ अपि भवन्ति मुहूर्तशब्दस्तु पुल्लिङ्गः अतः पुल्लिङ्गेनैव तेषां नामानि एवं निर्दिश्यन्ते एवं रूपेण बहुधा सर्ववेदाङ्गानामपि ज्ञानं परस्परापेक्षं दृश्यते अपि तु तेनैव समग्रतया वेदार्थः सम्यक् अवगतो भवति तेनैव सर्वफलसिद्धिरपि भवति दाता रात्रिवृत्तान्तानाम् ईषद्दाता नाम आरम्भयिता इत्यर्थः रात्रेः धर्मः अन्यः दिवसस्य दिनस्य धर्मः अन्यः तत्र सात्विक राजसादिकम् अहस्सु भवति तामसप्राचुर्यं भवति रात्रौ तदनुगुणकार्याण्येव क्रियते तदनुगुणमेव फलं लभ्यते इत्यादिकमपि तदपि अग्रे वक्ष्यामः एवं भवति वैदिकसाहित्यस्य अर्थविज्ञानं दुष्करम् अपि तु बहु उपयुक्तमस्ति इति कृत्वा तत्र परिश्रमः सफलः भवति वेदमेव जपेन्नित्यं यथा कालम् अतन्द्रितः इत्युच्यते तेन एवं रूपेण प्रत्येकैकस्य अनुवाकस्य तस्य अर्थज्ञानार्थं विभिन्नप्रकारेण प्रायोगिकरूपेण अस्माभिः एवं क्रियते मया यदा अध्याप्यते एवं रूपेण टेबल्स् भवन्ति चार्ट्स् भवन्ति डयाग्राम्स् भवन्ति मैप्स् भवन्ति विभिन्नप्रकारेण मया तत् तर्हि तत्र छात्राः अपि बहु सम्यक् अनुभवन्ति तेषामपि तत्र श्रद्धा रुचिश्च वर्धते इति पश्यामः एवं रूपेण तत्र अपरपक्षाहानि चत्वारः कोष्ठकाः गताः तर्हि इदानीं पूर्वपक्षसम्बन्धिनः अनन्तरम् अपरपक्षाहानि एवं रूपेण प्रस्तुतम् अष्टदकं सर्गस्तुतं कल्याणं विश्वरूपं शुक्रममृतं तेजस्वी तेजस्समिद्धम् अरुणं भानुमन्मरीचिमादाभीतपस्तपस्वते तत्र शब्दानां बहु वैशिष्ट्यं विद्यते धातूनां वैशिष्ट्यमस्ति कस्य समयस्य कीदृशशब्दः श्रुतौ प्रयुक्तः तत्तद्गुणकः सः कालः इत्यवश्यं ज्ञेयं भवति एतदर्थमपि बहु तत्र परिशोधनादिकम् अनुसन्धानादिकं कर्तुम् अवकाशो विद्यते अपि तु कैश्चित् एतत् स्वीकृत्य श्रद्धया परिश्रमेण च यदि क्रियते तदेव तपः भविष्यति ते तपस्विनः भवन्ति एवं रूपेण अपरपक्ष अहर्मुहूर्ताः अह्नां नामान्युक्तानि तत्रत्य पञ्चदश मुहूर्तानां सविता प्रसविता दीप्तो दीपयन् दीप्यमानः ज्वलन् ज्वलिता तपन् वितपन् सन्तपन् रोचनो रोचमानश्व शुम्भो शुम्भमानो वामः सन्तपन् ಇದು ತಪ್ಪು 11 रोचनो रोचो रोचनः इति स्यात् ज्वलितः इति न कश्चन तमीकरिष्यते भवति एवम् अपरपक्षरात्रीणां नामानि सुता सुन्वती प्रसुता सूयमानापि शूयमानापीति प्रभा सम्पादयन्ति तर्पयन्ति कान्ता काम्या कामजाता विष्णुती कामदुघा इत्येते तासां तत्र रात्रीणां नामानि भवन्ति रात्रिमुहूर्तानाम् अभिशास्तानुमन्तानन्दो मोदः प्रमोदः आसादयन् निषादयन् सकं साधनस्तकं सन्नः सन्नः आभूर्भुः प्रभुः शम्भूर्भुवः तत्र केषाञ्चन एक एव धातुः प्रयुक्तः एकस्यैव अर्थस्य
किञ्चिदिव अवान्तरभेदेन तत्र आसादयन्नादयः पञ्च आवेशयन्नादिभिः व्याख्याताः। पूर्वम् आवेशयन् इत्यासीत्, तत्र विषधातुरासीत्, तत्र सदुधातुरस्ति। चन्द्रक्षयेण उपक्षेण शक्तिजनकत्वात् सीदति ग्रहणम्। अस्य धातोः अत्र प्रयोगः अस्मात् हेतोः इत्यपि तत्र एतत् सर्वम् अस्माभिः ज्ञेयं भवति। एतत् मनोवृत्तिज्ञानार्थं बहु उपकारकं भवति। कालेन साकं मनसः वृत्तिभेदः यथा भवति एवं पूर्वपक्षाणां नामानि, शुक्लपक्षाणां नामानि 12 मासेषु पवित्रं भविष्यन् भूतो मेध्यः यशो यशस्मान् आयुरमृतः जीवो जीविष्यन् स्वर्गो लोकः। तत्र एकैकस्य शब्दस्यापि यदि अर्थं पश्यामः, स्वर्गः इत्यत्र सर्वत्र स्वर्गलोकः इत्यर्थो नास्ति। स्वर्गः इत्यस्य 11 मासस्य शुक्लपक्षस्य नामाप्यस्ति। लोकशब्दस्यापि 12 मासेषु एकसंवत्सरगत 12 मासेषु 12 मासस्य नामापि तत्रत्य पूर्वपक्ष शुक्लपक्षनामापि लोकः इत्यस्ति। अतः एकशब्दस्य साक्षात् शब्ददर्शनादेव एतदेव इत्यर्थः न निर्णेतुं शक्यः। अर्थात् प्रकरणात् लिङ्गात् औचित्यात् देशकालतः शब्दार्थाः सम्प्रवक्ष्यन्ते, न शब्दादेव केवलात् इति नियमोऽपि विद्यते। अतः वेदेषु अर्थज्ञानं क्लिष्टम् अपि तु बहु सम्यक् स्थापितं विवृतं महर्षिभिः। तत्र परिश्रमेण एतद् अवश्यं साधयितुं शक्यते। अतः तत्र एवं रूपेण एकैकस्यापि तत्र तु शब्दो विद्यते, मन्त्रः पठ्यते, तेन किमुच्यते, तत्र कुत्र प्रयोजनमस्ति, तेन किं लोकस्य लोककल्याणाय उपकुरुते इत्यादि तत्रैव अन्वेषणं बहु उपयुक्तं भविष्यति। एवम् अपरपक्षाणां नामानि तत्र प्रत्येकस्य 12 मासेषु सः स्वान्तः यानोजस्वान्तः मानः जयन् विजयन्तु द्रविणो द्रविणोदाः आर्द्रपवित्रो हरिकेशो मोदः प्रमोदः इत्यादि एवं 12 नामानि 12 कृष्णपक्षाणां संवत्सरगतानाम्। अनन्तरं मासानां नामानि अत्र 13 अस्ति। अरुणो ऋणरजः पुण्डरीको विश्वजिदभिजित् आर्द्रः पिन्वमानोन्नवान् रसवान् निरावान् सर्वौषधः सम्भरो महस्वान्। येषाम् अर्थाः अपि अत्र विवृताः सन्ति। अत्र कश्चित् अस्माभिः अन्यदपि योजितम्। अत्र वेदे एवं मासानां नामानि दृश्यन्ते। अरुणः, अरुणरजाः, पुण्डरीकः, विश्वजित्, अभिजित्, आर्द्रः, पिन्वानः इत्यादि। चान्द्रमाने अद्यत्वे प्रयोगे फाल्गुनः, चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, श्रावणः, प्रोष्ठोदः इत्यादि उच्यते। सौरे तपस्यः, मधुः, माधवः, शुक्लः, शुचिः, नभः, नभस्य आयुषः, ऊर्जा इत्यादि। अनन्तरम् एतत् महस्वान् इति अन्ते यद् दृश्यते, अधिकमासत्वेन महत्त्वकारित्वात् महस्वान् 13 इति भट्टभास्करेण विवृतम्। इंटर कैलरी मंथ इति वदन्ति। अनयोर्मध्ये चान्द्रसौरादि योजनमध्ये वर्षत्रयं यावत् एकः अधिकः मासः यदा भवति कुत्रापि भवितुमर्हति, तत्र पूर्वार्धे भवति इति सामान्येन पश्यामः। तत्र तस्यापि किञ्चित् विशिष्टं नाम दत्तमस्ति, नाम निर्दिष्टमस्ति श्रुतौ। एवं रूपेण आधुनिकेन सह मिलित्वा यदि वैदिकं ज्ञानमपि सम्यक् अधीयते तर्हि बहु उपकाराय भविष्यति, बहु सन्तोषार्थमपि भवति, स्वसन्तोषमपि। अतः एवं रूपेण तेषां चयनं क्रियते। नाम चयनात् अस्माकं किं किं प्रयोजनं, कथं तस्मात् अस्माकम् अभीष्टसिद्धिर्भवति इत्यपि तत्र सम्बन्धः ज्ञातुं शक्यते। एवं मुहूर्तमुहूर्तानां विषये अहोरात्रमुहूर्तमुहूर्ताः अन्ये वा भवतु रात्रौ वा भवतु पञ्चेष मुहूर्ताः भवन्ति अन्ये रात्रौ च। येषां पञ्चदशानामपि मुहूर्तानां मुहूर्ताः इति यदुक्तं 15तम अंशः 115 यद्भवति तेषाम् इदानीं तदानीमेतर्हि क्षिप्रमजलम् आशुर्निमेष फणोद्रवन्न तिद्रवन्न स्वरगस्वरमान आशुराशीयाञ्जवः इति येषां नामानि सन्ति। तत्र एकैकस्यापि शब्दज्ञानम्, अर्थज्ञानं, प्रयोगज्ञानं यदि मिलित्वा यदा अनन्तरं तस्य कृते आधुनिकसौकर्यादिकं यदस्ति तदुपयुज्यापि प्राचीनकाले कीदृशी जनानां तत्र मेधा आसीदिति अभ्यूहितम् एतत् सौकर्याय कल्पते। अत्र अनन्तरं नाचिकेतचयनम् इत्यस्ति। तत्तु द्वितीयप्रश्ने अस्ति। काठके प्रथमप्रश्ने सावित्रचयनं, तत्र बहु विषयाः उक्ताः सन्ति। एकेन उपाख्यानेन तत्र सावित्रविद्या इन्द्रेण भारद्वाज ऋषिं प्रति
उपदिष्टम् इत्यपि तत्र श्रुतिर्वक्ति तत्रैव दृश्यते अनन्ता वै वेदाः इति तत्र उपाख्यानमेवमस्ति भरद्वाजोः त्रिभिरायुर्भिर्ब्रह्मचर्यमुवास वर्षशतम् एकस्य आयुर्भवति तस्यापि एकशतं वर्ष आयुरासीत् तावत्पर्यन्तं सः ब्रह्मचर्यमेव वेदाध्ययनमेव कुर्वन्नासीत् तदनन्तरम् इन्द्रस्य अनुग्रहेण द्वितीयमपि आयुः लब्धवान् तस्मिन्नपि 200 समाप्तिपर्यन्तं वेदाध्ययनमेव कुर्वन्नासीत् पुनरपि तृतीयं तेन आयुः पृष्ठं लब्धं तत्रापि भरद्वाजोः त्रिभिः आयुर्भिः ब्रह्मचर्यम् उवास अनन्तरं चतुर्थमपि आयुः सः इष्टवान् तत्समये इन्द्रं पृच्छति तदा इन्द्रः दृष्टवान् अनेन किं कर्तुम् इष्यते किम् एषः साधयितुमिच्छति त्रिभिरायुर्ब्रह्मचर्यमुवास तगं जीर्णिग्यस्थविरगं शयानं शरीरं जीर्णं सञ्जातं जीर्णे स्थविरः बहु वृद्धः अभवत् 300 वर्षीयः खलु वृद्धं जीर्णिं शयानं उत्थातुं वा उपवेष्टुं वा न शक्नोति अतः तदा शयाने एव तिष्ठति जीर्णी अस्ति स्थविरोऽस्ति शयानोऽस्ति अथापि वेदाध्ययनं कर्तुम् इच्छति इन्द्र उपवृज्योवाच इन्द्रः तं प्रति आगत्य पृच्छति भरद्वाज यत्ते चतुर्थमायुर्दद्यां चतुर्थमपि आयुः दातुं शक्नोमि अपि तु यदि दीयते किं करिष्यति किमेनेन कुर्या इति सः वदति ब्रह्मचर्यमेव येनेन चरेयमिति होवाच सन्देहः नास्ति जानन्नेव पृच्छामि एतदर्थमेव वेदाध्ययनमेव अग्रे सारयामि इति तेन उक्तम् तर्हि इन्द्रः वदति तर्हि कति आयुंषि अपेक्षितानि भवेयुः इति भवतः कल्पना अस्ति वा इति सः पृच्छति केवलम् एवं रूपेण एतत् साधयितुं न शक्यते भोः इति तर्हि सः एतत् तस्य सम्यक् अवगतं भवतु इत्यर्थे झटिति इन्द्रः गिरित्रयं पर्वतत्रयं सृजति तगं हत्रीन् गिरिरूपान् अविज्ञातानि वदर्शयान् चकार पूर्वं नासन् इदानीं झटिति उत्पन्नाः पर्वतत्रयं तत्र दृश्यते गिरिरूपान् अविज्ञातानि वा इतः पूर्वं तेन न ज्ञाताः न दृष्टाः नूतनतया इदानीं दृश्यन्ते तान् प्रदर्शयति भोः भरद्वाज पश्य सहोवाच भरद्वाजेत्यामन्त्र्य वेदा वा एते सर्वे वेदाः भवन्ति अनन्ता वै वेदाः तर्हि एवमपि वदति तेषागं हैकैकस्मान् मुष्टिना ददे एकैकस्मात् पर्वतात् इन्द्रः एकैकां मुष्टिं मृदं गृहीत्वा तस्मै प्रदर्शयति यत्पर्यन्तम् एकैकस्मान् मुष्टिना ददे सहोवाच भरद्वाजे वेदा वा एतद्वा एतैः त्रिभिरायुर्भिरन्ववोचथाः त्रिभिः आयुर्भिः 300 वर्षे भवता यावत् अधीतं तद् यदेव इति मुष्टित्रयं तेभ्यः पर्वतेभ्यः उद्धृत्य प्रदर्शयति अथ इतरदननोक्तमेव यदवशिष्यते तत्सर्वं न अधीतं भवता इदानीं चिन्तयतु एवमेव वा कर्तुम् इच्छति भवान् इति सः पृच्छति तत्समये किं भवति अनन्ता वै वेदाः एतद्वा एतैः त्रिभिरायुर्भिरन्ववोचथाः अथ इतरदननोक्तमेव तर्हि अनेन मार्गेण एतत् समापयितुं न शक्यते अतः एषः निर्बन्धः त्यज्यताम् अपि तु तस्य इच्छा या कामना अस्ति सा तु दुष्टा नास्ति सा श्लाघ्या एव भवति तेन प्रसन्नः इन्द्रः एवं तस्मै सावित्रम् उपदिशति सावित्रचयनं सावित्राग्निः सावित्रविद्या इति एतत् तृतीयं तत्र तस्मिन् प्रपाठके वेदेन उच्यते तदर्थमेव एतत् चयनं पूर्वमेतदस्माभिः प्रदर्शितं कालज्ञापनार्थमेव इयत्पर्यन्तं यावदुक्तम् एतत्तु प्रथम अध्याये विद्यते काठकनाम्नि तत्र सम्पूर्णतया सावित्रचयनसम्बन्धिविषयः पूर्वमन्त्राः उक्ताः तेषां कुत्र कथं योजनमिति श्रुतिरेव ब्राह्मणभागे वक्ति मध्ये अत्र बहु कामनार्थं बहुभिः एतत् सावित्रचयनं कृत्वा एतत् फलं लब्धम् इत्यपि मध्ये विवरणं ददाति अनन्तरम् अस्मात् किं भवति इत्युक्ते तत्र कश्चन बहु विशिष्टः अंशः ज्ञेयोऽस्ति अस्माकं सः वदति एतत्तु एते त्रिभिरायुर्भिः भवता अधीतम् अन्यत् अवशिष्टं सर्वम् अनधीतमेव तर्हि अनेन मार्गेण एतत् वेदाध्ययनसमापनं न शक्यते कर्तुम् एतत्तु तस्मै सम्यक् ज्ञापितवान् सोऽपि अवगतवान्
अपि तु तस्य मुखे क्लेशः दृश्यते। तर्हि मया यत् वेदोक्तमस्ति स्वाध्याय अध्येतव्यः इति तद्विषये एव खलु मया परिश्रान्तं, कुतः तत्र मम वैफल्यं जायते इति सा खेदं मुखे प्रदर्शयति। तर्हि इन्द्रः तं प्रति वदति, भोः भवान् उत्तम अधिकारी अस्ति, अतः भवते अहं सावित्रविद्याम् उपदिशामि इति वदति। ये हि सावित्रं विद्धि, आगच्छ अहं सावित्रं भवते उपदेक्ष्यामि। अयं वै सर्वविद्येति, सर्वविद्या सारभूता सावित्रिविद्या इत्यस्ति, तां भवते उपदिशामि। तस्मात् भवतः समग्रस्य अनन्तस्य वेदस्य प्रयोजनं भविष्यति, अपि तु एकैकशः वर्णशः त्वया अध्ययनं न कार्यम् इति तस्मै तत्समये वदति इत्यस्ति। अतः तादृशविशिष्टप्रयोजनदायकं सावित्रचयनम् इत्यग्रे वक्ष्यते। ब्रह्मणसाहित्यं कलोकतामाप्नोति इत्यादि समापयति अध्याये। एवं रूपेण एकैकस्य अंशस्य तत्र गत शिल्पशास्त्रम् इत्युक्ते एते सर्वे शिल्पे अन्तर्भवन्ति, अपि तु बहु विस्तृतं व्यायतं तस्य व्याप्तिरस्ति, तस्य विषयः विद्यते। अतः वैदिकांशेऽपि यदि वैदिकानां ईदृशज्ञानं सम्यक् भवति तर्हि तेन लोकक्षेमाय प्रयत्नः विधातुं शक्यते इति पश्यामः। अनन्तरं द्वितीयप्रश्ने नचिकेतसः यमेन साकं संवादः यत् कठोपनिषदि दृश्यते तदत्र ब्राह्मणे अपि दृश्यते। तदर्थं तत्र वरत्रयं तेन पृष्टमासीत् यमं प्रति। द्वितीयेन वरेण अग्निसिद्धिं सः प्रार्थितवान्। प्रथमेन वरेण पुनः पितुः सकाशं गन्तव्यं, पिता क्रुद्धः न स्यात् इति। तर्हि तत्तु तेन अभ्युपगतं यमेन। द्वितीयं वृणीष्वेति इष्टापूर्तयोर्मेक्षितिं ब्रूहि इति होवाच। इष्टञ्च पूर्तञ्च अक्षय्यं भवतु मम इति पृष्टवान् नचिकेतः द्वितीयेन वरेण। तदभ्युपगतं यमेन। तर्हि इष्टं पूर्तञ्च यागयज्ञादिकं तत्र सर्वत्र तस्मै तन्नाम्नैव एकः अग्निः तेन उत्पाद्य प्रदर्शितः उपदिष्टः। तदद्यापि जनैः उपयुज्यते। तस्य नाचिकेतः अग्निः इति नाम अस्ति। नाचिकेतम् अग्निञ्चिन्वानः इति श्रुतिरेव वक्ति। अतः एकैकस्मिन् बहु तत्त्वांशः निहितोऽस्ति। आधिभौतिकम् आध्यात्मिकम् आधिदैविकं सर्वं तत्र द्रष्टुं शक्यं। वेदानां त्रयीत्वम् एवम् अनुभवेन साकं ज्ञातुं शक्यते। तत्र द्वितीयप्रश्ने यदुक्तं तत्र प्रथमम् एकविंशति मन्त्राः उच्यन्ते। एकविंशतिरेव इष्टकाः भवन्ति नाचिकेतचयने, अपि तु विभिन्नप्रकाराः विभिन्नफलाय तत्र विहिताः सन्ति। अतः प्रथमं लोकः, लोकोऽसि स्वर्गोऽसि इति प्रारभ्यते। अनन्तरं तपोऽसि लोके प्रतिदेयं लोकः तपः, तेजः तृतीयं, समुद्रः चतुर्थम्, आपः पञ्चमं, पृथिवी षष्ठम्, अग्निः सप्तमम्, अन्तरिक्षम् अष्टमं, वायुः नवमः, द्यौः दशमम्, एवम् एकादशम् आदित्यः, द्वादशं चन्द्रमाः, त्रयोदशं नक्षत्राणि, चतुर्दशं संवत्सर इति, पञ्चमं ऋतवः, पञ्चदशं, षोडशं मासाः, सप्तदशम् अर्धमासः, अष्टादशं तत्र अहोरात्रे, अनन्तरम् एकोनविंशं पौर्णमासी, विंशं राट् इति, राडसि बृहति श्रीरसीन्द्रपत्नी धर्मपत्नी इति। अनन्तरम् अन्ते ओजो यशोऽसि बलमसि भ्राजोऽसि इत्युच्यते, ओजः इति अन्तिमम्। एवम् एकविंशतिमन्त्रात्मकं चयनमेतत्। केवलम् अत्र रक्तवर्णेन ये दृश्यन्ते ता एव इष्टकाः तत्र। एवम् आरभ्य प्रदक्षिणम् आगमिष्यति। पूर्वतः आरम्भः करणीयः। प्राचीदिक अत्र अस्ति, उदीचि अत्र अस्ति इति प्रदर्श्यते। प्राचो दिशः प्रारभ्य प्रदक्षिणक्रमेण एकविंशतिः निधेयानि भवन्ति इष्टकाः इति। हिरण्येष्टकाः वा अभ्युक्ताः शर्कराः वा। अञ्जनं नाम घृतेन लेपनं, शर्कराः नाम क्षुद्रपाषाणस्य शर्करा इति नाम भवति। अक्ताः शर्कराः वा यद्वा हिरण्येष्टकाः वा एकविंशतिः उपयुज्यन्ते। परिमण्डलाकारं स्युः, इतः प्रारभ्यन्ते इत्यस्ति। अपि तु अत्र विभिन्नप्रकाराः विभिन्नफलार्थं तद् अग्रे उच्यते। अस्मिन्नेव प्रपाठके पूर्वं मन्त्राः उच्यन्ते, तदनन्तरं तेषां प्रयोगः उच्यते, तत्र उपाख्यानम् उच्यते। तत्र भरत उशने हवै वाजश्रवसः सर्ववेदसन्ददौ इति गौतमः वाजश्रवः कश्चन यागं कृतवान्, तस्य पुत्रः नचिकेतः। पिता यज्ञे यदा दक्षिणाम् अददात् तत्समये तेन दत्ताः गावः अनुपयुक्ताः स्युः प्रतिगृहीतुः इति मत्या धर्मश्रद्धया अनेन पृष्टं मां कस्मै दास्यति इति
वृद्धः पिता यमाय ददामि इत्युक्तवान्। अनन्तरं सः यमं प्रत्येव गच्छति अशरीरिणा वाक्येन चोदितः गत्वा अनन्तरं ब्रह्मज्ञानमपि लभते इति दृश्यते तत्। तत्र तादृशवैशिष्ट्ययुक्तमेतदित्युक्त्वा अन्ते अस्य विभिन्नकामनार्थं विभिन्नप्रकारेण येषामेव एकविंशति इष्टकानां विभिन्नप्रकारेण उपधानं कर्तुं शक्यते इत्युच्यते। पशुकामस्य चतुरश्रं रूपं स्यात्। पंच पुरस्तात् पंच दक्षिणतः पंच पश्चात् पंचोत्तरतः एकां मध्ये इति वदति। तत् पशुकामस्य कृते एवम् आकारेण स्यात्। ते मन्त्राः ते एव भवन्ति, इष्टकापि तावत्येव, अपि तु तेषाम् आकारे तत्र इयदङ्गुलं स्यात् इत्युच्यते। तादृशस्य परिमाणार्थं शिल्पापेक्षा अस्ति, शिल्पापेक्षा अस्ति, वास्तुपेक्षा विद्यते, दिगादिज्ञानम् अपेक्षितं भवति। मन्त्राः ते एव सर्वत्र भवन्ति। एवं ज्यैष्ठकामः, यशस्कामः, प्रजननकामः इत्यादीनां कृते तत्र एकतः तिस्रः इष्टकाः, अन्यतः 7 इष्टकाः भवन्ति इति। 7 पुरस्तात्, 3 दक्षिणतः, 7 पश्चात्, 3 उत्तरतः, एकां मध्ये इत्यादि श्रुतिः वक्ति। एकैकस्य अस्मात् अस्य फलस्य कीदृशसम्बन्धः इत्याद्यपि अनुसन्धानं कर्तुं शक्यते। तत्र बहु तत्त्वं निहितं विद्यते। अतः एषा वै सर्वविद्या विद्या इति इन्द्रेण उक्तम्। एवं ज्यैष्ठकामस्य एकतः प्राचीं दिशं प्रति मध्यादारभ्य एकविंशतिरपि प्राचीरेवोपदधे इत्यस्ति। तर्हि एवम् एकः अन्यः मार्गः। एवं स्वर्गकामस्य कृते मध्यस्य पार्श्वद्वयमपि दृष्ट्वा वामतः आरभ्य दक्षिणपर्यन्तं प्राक्पर्यन्तं गच्छेत्, पश्चिमतः आरभ्य प्राचीपर्यन्तं गच्छेत्। एवं रूपेण स्वर्गकामस्य कृते। अनन्तरं तृतीये प्रश्ने काठकेषु इष्टयः इति काचन उच्यन्ते। तत्र दिवश्येनयः इति केचन, दिवश्येनयः एवम् अपाघाः इति। दिवश्येनयः इति 7 तादृशाः। तत्र तेषाम् अभिमान्यः देवताः सन्ति, अधिष्ठात्र्यः, तेषां श्येनरूपत्वमस्ति इति कुत्रचित् विव्रियते। ते तत्र स्थित्वा रक्षणं कुर्वन्ति। स्वर्गस्य 7 द्वाराणि भवन्ति, द्वाररक्षकत्वेन एताः देवताः 7 स्वद्वाराः भवन्ति, द्वाररक्षकाः तेषां नामानि, तेषां कृते तत्र इष्टिः क्रियते। तत्र त्रिहविष्काः अग्नये कामाय इति प्रथमं सर्वत्र, द्वितीयम् अत्र आशायै चरुं, द्वितीयं चरुर्भवति, तृतीयं पुनः आज्यहोमः। एवं त्रिहविष्का एषा इष्टिः। तत्र 7 इष्टयः भवन्ति, 7 द्वाराः सन्ति इति कृत्वा ते एकैकस्य कृते तत् एवं शब्दः तत्र प्रयुक्तः। तेषाम् अर्थः अस्माभिः भाष्यात् अत्र उद्धृत्य प्रदर्शितोऽस्ति। स्वर्गलोकः गन्तव्यः, मार्गः अस्ति, मार्गः अवरुद्धः, तत्र द्वाराणि सन्ति, द्वारे कश्चन रक्षकः विद्यते। अनेन होमेन यः इष्टवान् तस्मै अनुमतिर्दीयते, सः गन्तुं शक्नोति। एवं रूपेण श्रुतिः प्रदर्शयति। तर्हि तत्र द्वाररक्षकाणां नामानि दिवश्येनयः इष्टयः एवं। तत्र आशा प्रथमां रक्षति, कामो द्वितीयां, ब्रह्म तृतीयां, यजस्य चतुर्थीम्, आपः पञ्चमीम्, अग्निर्बलिमान् षष्ठीम्, अनुवित्तिः सप्तमीम्, अनुहवै स्वर्गं लोकं विन्दति य एताभिरिष्टिभिर्यजते। एवं यवुचैना एवं वेद। कश्चित् इष्टिं करोति, अन्यः कश्चित् समीचीनतया जानाति, तत्प्रयोगं सम्यक् जानाति, उभावपि तेषाम् अक्षयरूपेण स्वर्गादिफलं लभ्यते इति श्रुतिर्वक्ति। एवं तत्र प्रदर्शनमपि अपेक्षितम् इति मया तत्र निर्बन्धः क्रियते। यदि यत्र कुत्रापि वैदिकविद्यायाः अध्ययनम् अध्यापनं भवति, किञ्चिदिव नूतनता यातयामता यथा न स्यात्, यथा तत्र अभिरुचिः वर्धेत, यथा स्वसन्तोषः आत्मसन्तोषोऽपि भवेत्, तादृश उद्यमः परिश्रमः सर्वत्र अस्माभिः विधेयः। तदर्थमेव विभिन्नप्रकारेण अहं प्रदर्शयामि। केवलं स्थालीपुलाकरूपेण किञ्चित् यदि श्रवणादपि दर्शनं वरम् इति सामान्येन एतद् अनुभवसिद्धमस्ति। तद्वत् अत्र प्रयोगो भवतु इति कृत्वैव एतत् स्वीकृतं। तैः ज्ञानन्दमहाभागैः पृष्टं, मया उक्तं भवतु भोः, अहं श्रुतिमधीतवान्, अर्थं किञ्चित् जानामि, अपि तु प्रदर्शनं न, तत्र प्रस्तावनं नाम तदर्थं सर्वेषाम् उपयोगाय किञ्चित् करणीयम्। एतदेवं सिद्धीकृतम्। एतत्तु 7 प्रथमं दिवश्येनयः इति द्वाररक्षकाः स्वर्गस्य उक्ताः। एतत्तु एकस्मिन् अनुवाके एतद् दृश्यते। येषां मन्त्राः उक्ताः, अनन्तरं तत्र याज्य अनुवाक्य इत्यादयः, होमः तया इष्टिः कथं क्रियते इति तद्विवरणं लभ्यते। तृतीयप्रश्नस्य प्रथमतः
दिवश्येनि इष्टयः उक्तः काटके अनन्तरम् अपाघाः इति अघनाशकाः इत्यर्थः पापमोचकाः तत्र पञ्चद्वाराः भवन्ति तेषां पञ्चद्वारक्षकाः भवन्ति तत्र अत्रापि पञ्च इष्टयः त्रिहविष्काः हविस्त्रयम् एकैकत्र भवति अग्नये कामाय प्रथमं द्वितीयं तपसा तपः प्रथमागं रक्षति श्रद्धा द्वितीयां सत्यं तृतीयां मनश्च चतुर्थीं चरणं पञ्चमीम् अनुभवे स्वर्गं लोकं विन्दति एताभिरिष्टुभिर्यजते यौचैना एवं वेद इति श्रुतिः वक्ति अतः अत्र तपसे चरुं श्रद्धायै चरुं सत्याय चरुं मनसे चरुं चरणाय चरुम् इति मध्यमहविषि चरुः उपयुज्यते पूर्वस्य अन्तिमस्य च घृत आज्याहुतिः भवति एवं रूपेण त्रिहविष्का एवं द्वेधा इष्टिः तत्र एकैकस्यापि कृते बहु विवरणं श्रुत्या एव दत्तमस्ति येषां द्वाराणां नाम्नां विषये विशेषतया तत्र प्रस्तावः कृतः अनेन एतत् साध्यते अस्य एवं लक्षणम् इति तत्र मन्त्राः उक्ताः सन्ति तेषां तस्मात् बहु ज्ञानम् अस्माकं लभ्यते तर्हि तपो नाम किम् उपवासादिकं कायशोधकं शरीरशुद्धिकरम् इत्यर्थः श्रद्धा श्रुतिस्मृत्यादिकर्मसु आदरः उत्साहः कुतूहलम् एवं सति साधु सत्यम् इति शब्दः तत्र सत्यभावः सत्सु साधुत्वं सत्यभावः तथा वर्तनं सत्यं शब्देन उच्यते तथा सत्यं एकद्वारेण उच्यते येभिः साधनैः कश्चन यजमानः स्वर्ग अनुभव स्वर्गसुखं प्राप्नोति इत्यर्थः मनः अन्तःकरणं मनः ज्ञायते चरणं नाम धर्मः आचरणं धर्मञ्चर इति विधिरस्ति चरणं नाम धर्मः आचरणमेव एतत् पञ्चकं पूर्वं सप्त आसीत् आशा स्वर्गलिप्सा स्वर्गं लब्धुमिच्छा कामो नाम लिप्सायाः उत्तरकालं फलसाधनेषु उपादित्सा इदम् अनेन साधयामि आशा कामयोर्मध्ये कश्चन भेदोऽपि विद्यते यतः उभयमपि उक्तमस्ति कश्चन क्रमोऽपि विद्यते प्रथमम् आशा अनन्तरं कामः इति तेन पूर्वम् उद्देश्यस्य विषये इच्छा स्वर्गलिप्सा स्वर्गं लब्धुमिच्छा अनन्तरं तदर्थं लिप्सायाः उत्तरकालं फलसाधनेषु तदर्थं किं किं करणीयं साधनानां सम्भारः अनन्तरं तस्य अनुष्ठानम् इति भवति अनन्तरं ब्रह्म तृतीयम् आत्मा मन्त्रो वा परमात्मनोपि ब्रह्मशब्देन व्यवहारः शक्यते एवं स्वस्यापि निर्देशः मन्त्रस्यापि निर्देशः वेदस्तत्त्वं तपो ब्रह्म इति कोशो विद्यते ब्रह्मशब्दः वेदमपि वक्ति मन्त्रं वक्ति यज्ञः इष्ट्यादिः आपः यज्ञसम्पादनद्वारेण वृष्टिसाधन्यः इति स्यात् इष्टसाधन्योऽपि भवितुमर्हति इष्टैरपि साधनं भवति अग्निः बलिमान् बलिमत्वगुणविशिष्टः अग्निः अत्र देवता बलिः पूजावान् पूजायुक्तः इत्यर्थः अनुवित्तिः साधनानुष्ठान अनन्तरमेव साध्यलाभः विना विलम्बं झटिति यावता साधनं समाप्तम् अतिशयितं साधनं साधकतमम् इत्युच्यते खलु साधकतमं करणम् इति सूत्रम् एवं साधनानुष्ठान अनन्तरमेव समनन्तरमेव साध्यलाभः एवं तत्र इष्टिषु मन्त्रज्ञानम् अर्थज्ञानं प्रयोगज्ञानम् इत्यादिकं यदा भवति तर्हि बहु सौकर्याय कल्पते इति वयं पश्यामः अनन्तरं काटकचयने एतदनन्तरं तस्मिन् तृतीये प्रश्ने चयनद्वयम् अन्यदप्युक्तं चातुर्होत्रम् इत्येकम् अनन्तरं वैश्वसृजम् इत्यन्यत् विश्वसृजः प्रथमाः सत्रमासत इत्युच्यते अतः तत्र जगत्सृष्ट्यर्थं या मानसी यज्ञ मानसं यज्ञं कृतं तत् पुरुषसूक्ते उच्यते यत् कायिकं कृतं तत् वैश्वसृज तत्र विश्वसृजः प्रथमा सत्रमासत सहस्रसमं प्रसूतेन यन्तः सहस्रसंवत्सरं तैः कृतम् इत्युच्यते अनन्तरं तत्र विचारः मीमांसायामपि बहु तद्विषये उच्यते सहस्रसंवत्सरं कस्यापि आयुरेव नास्ति इति पृष्ट्वा तत्र संवत्सरशब्दस्य दिनम् इत्यर्थः सहस्रदिनानि इति सिद्धान्तः कृतो विद्यते एवं तत्र एतदुभयमपि तस्मिन् काठकचयने अन्तर्भवति अत्रापि इष्टकानां संख्या न्यूना एव भवति तत्र चातुर्होत्रस्यापि विश्वसृष्टिकारणत्वं तत् बहु विवृतं विद्यते वेदान्तेपि एषः तत्र विषयवाक्यत्वेन ब्रह्मसूत्रेषु दृश्यते एवं रूपेण अत्र आहत्य 750 इष्टकाः भवन्ति तत्र संख्या अस्माभिः प्रदर्शिता कुतः आरभ्य कस्यां दिशि कियत् किं किं करणीयम् इति तदर्थम् अग्रे विवरणमपि कोष्टकरूपेण दत्तमस्ति
पारायणादधिकं तस्य प्रयोगः अर्थावगतिः अपेक्षिता तत्सर्वं शिल्पशब्देन मेधाविर्वा भवतु कर्मकारो वा भवतु करकौशलवान् वा भवतु सर्वं तत्र शिल्पशब्देन अन्त तत्र सङ्गृह्यते इत्यर्थः एवं तत्र पूर्वं पूर्वदिशि पूर्वस्यां दिशि योजनं भवेत् अनन्तरं दक्षिणस्यां दिशि भवेत् अनन्तरं उत्तर पश्चिमस्याम् अनन्तरम् उत्तरस्यां दिशि अनन्तरं मध्ये एवं रूपेण विभिन्न सङ्ख्याकाः भवन्ति तत्र कारणमपि उक्तमस्ति एतत् सर्वम् अन्यत्र अन्यस्मिन् प्रश्ने ब्रह्ममेधाख्यप्रश्ने विवृतमस्ति तेषां मन्त्राणाम् अत्र विनियोगः तदस्माभिः अत्र प्रदर्शितमस्ति बोधायनेन श्रौतसूत्रे बहु विस्तरेण उक्तं सर्वम् एकत्रीकृतमस्ति एतत् सर्वम् अस्माकं वेब्सैट् मध्ये लभ्यते तदेव मया उद्धृतम् एतत् सर्वं 30 वर्षेभ्यः मया बहु तत्र भगवत्सङ्कल्पेन आचार्यादीनाम् अनुग्रहेण एतत् कृतमस्ति अद्य अत्र एतदुक्तं मया उत्तरम् अन्तिमं तावत् वैश्वसृजम् इति अस्ति श्वः शुम्भसूत्रविषये सूत्रे किं किम् उक्तमस्ति तदेव अग्रे वक्ष्यामि तत्र अवश्यम् एतत् जानते मया पूर्वमेव उक्तमासीत् 6 व्याख्यानानि भवन्ति षण्णामपि विषयः पूर्वं मया प्रदर्शितोऽस्ति अद्यापि वक्ष्यामि प्रथममासीत् उपोद्घातः विद्यास्थानानां विभागः अनन्तरं वेदेषु शिल्पशास्त्रविषयः इति प्रथममासीत् अद्य वेदाङ्गेषु कल्पमध्ये श्रौतसूत्रेषु चयनविषयकः अद्य स्वीकृतः श्वः शुल्बसूत्रे येषां कृते प्रयोगाद्यंशः स्वीकरिष्यते एवं भवतु किञ्चित् उक्तं वा केनचित् इदानीं स्थापयामि एतदेव अन्तिममस्ति तस्मात् अद्य समाप्तिर्भविष्यति अत्र आहत्य एवं किमुक्तं केनापि किञ्चित् उक्तं तेषामपि तत्र कति इष्टकाः के तत्र अन्तर्भवन्ति अत्र यदि पश्यामः सृष्ट्यर्थं ये सम्भाराः अपेक्षिताः ते सर्वे अत्र इष्टकात्वेन उपयुज्यन्ते एकैकस्य मन्त्रस्य वैश्वसृजं काण्डं हविवाडार्षेयं यच्चामृतं यच्चमर्त्यम् इत्येव प्रारभ्यते यत् नित्यं भवति यत् अनित्यं भवति तादृशं सर्वं वस्तु अत्र मनसा कल्प्यते इष्टकात्वेन अपि तु तस्य प्रतिनिधित्वेन काचित् इष्टका तत्र निक्षिप्यते इत्यर्थः यच्च अमृतं यच्च मर्त्यं यच्च प्राणिति यच्च न सर्वास्ता इष्टकाः कृत्वा उपगा मधुधा दधे तेन ऋषिणा तेन ब्रह्मणा तया देवत्याङ्गिरस्तु ध्रुवासीद इति प्रथमस्य मन्त्रस्य एवम् एकैकस्य मन्त्रस्य एवं रूपेण ये स्त्रियः पुमांसः एवं रूपेण ये भवन्ति ते सर्वे ये पांसवः भवन्ति ऊषाः सिकताः अश्मानः विरुधः ओषधयः वनस्पतयः ग्राम्याः पशवः द्विपादः पशवः एवम् एकैकस्य अत्र 18 तत्र बाह्यायां परिमण्डलरेखायाम् 18 इष्टकाः उपधीयन्ते मध्यमे 15 भवन्ति अभ्यन्तरायां रेखायां 15 उपदधाति सर्वा दिशः इत्यादि दिगाग सर्वेषां तत्त्वानाम् अत्र इष्टकात्वेन उपयोगः विनियोगः श्रुतौ उक्तो अस्ति तस्मात् बहु ज्ञातव्यमपि विद्यते दिशः अन्तरिक्षम् आन्तरिक्ष्यम् उदारान् ध्वनिं मरीचीन् विद्युतः स्रवन्तीः तपः वायुम् अग्निः सत्य इत्यादयः अत्र द्वितीये अन्तिमे तत्र नवैव भवन्ति अभ्यन्तरायां रेखायां नव उपदधाति सर्वान् दिवगं सर्वान् देवान् दिवि दिवं तारकाः ऋतः इतिहासपुराणम् अहोरात्राणि ऋतवः भूतानि इत्यादि भवति अतः एतत् सर्वं सृष्ट्युपयुक्तानि अस्मात् यज्ञात् जगत् सृष्टमासीत् प्रजापतिभिः विश्वसृजः प्रथमाः प्रजापतयः सत्रमासत तैः एवं वैश्वसृजसत्रं यतः एतत् सहस्रदिनात्मकमासीत् वर्षत्रयं यावदासीत् तस्मात् एतत् सर्वं सञ्जातम् इत्यादि ज्ञायते भवतु अद्य अत्र स्थापयामि श्रौतोक्तविषयाः अद्य मया सङ्गृहीताः अग्रे शुल्बसूत्रविषये तावत् शुल्बशब्दे मानं कथं भवति किं किं विवृतमस्ति इत्यपि अग्रे पश्यामः एवम् एकैकस्य विद्यास्थानस्य शिल्पेन सम्बन्धोऽस्ति इत्येव समग्र व्याख्यानमालायां प्रतिपादयितुम् इष्यते इति समीचीनम्
केनचित् किञ्चित् प्रष्टव्यमस्ति चेत् मध्ये पृच्छन्तु, यद्वा अन्ते तदर्थं किञ्चित् समयः दातुं शक्यते। भवन्तः एव तद्विषये निर्णयं कुर्वन्तु। केवलं मम पक्षतः एव किञ्चित् वचनमिति मास्तु। तदर्थमपि श्वः आरभ्यापि भवन्तः अद्यापि किञ्चित् इदानीं करणीयं चेत् केनचित् किञ्चित् प्रष्टव्यं ज्ञातव्यं चेत् भवतु, ते अवकाशः अवश्यं भवतु। यद्वा मया एकघण्टापर्यन्तम् उच्यते, भवद्भिः अर्धघण्टात्मकं प्रश्नोत्तरं भवति, तदपि शक्यते। यथा भवन्तः सूचयन्ति, सर्वेषां यावता अत्युपयोगी भवेत् तथा अस्माभिः करणीयं। भवतु। आम् आचार्याः, हा। भवद्भिः यद् व्याख्यानम् अत्र प्रदत्तं तेन व्याख्यानेन अत्रत्यानां सर्वेषां जनानां ज्ञानम् अतीव वर्धितं। यतोहि यद्यपि अहं वैदिकः नास्मि, साहित्यिकः, तथापि ज्ञानवर्धकेनानेन व्याख्यानेन यावत् अस्माकं ज्ञानं वर्धितं, तेन ज्ञानेन अहम् अतीव मोदे। न केवलम् अहम्, अतीव अत्रत्याः केन्द्रे स्थिताः सर्वेपि अनुसन्धातारः, प्रशिक्षवः अपि मोदन्ते। तर्हि भवताम् अत्र यत् गभीरज्ञानवर्धकं शिल्पशास्त्रमाश्रित्य वेदेषु याः इष्टकाः भवन्ति, तासाम् इष्टकानां विवरणम् अत्र भवद्भिः प्रस्तुतम्। अत्रापि केन्द्रे सुपर्णचिति यागे इष्टकानां का संख्या भवति, तस्य कियत् परिमाणं भवति, अत्र लघु लघु काष्ठ इष्टकारूपेण संग्रहणं जायते। तत्र सार्ध सप्तसहस्रात्मकाः इष्टकाः संगृहीताः। अग्रेपि कार्यं प्रचलति। तर्हि अनेन व्याख्यानेन तत्र अस्माकं मार्गः अतीव प्रशस्तः भविष्यति इति कृत्वा बारं भवतः प्रति धन्यवादं समर्पयामि केन्द्रपक्षतः। अग्रेपि एतादृशेनैव व्याख्यानेन वयं सर्वे लाभान्विताः भविष्यामः इति कृत्वा पुनः भवतः अनुरुन्धे यत् अग्रिमे काले पुनः भवन्तः आगत्य ऑनलाइन माध्यमेनैव यथा सौकर्यं भवति व्याख्यानं कुर्वन्तु इति कृत्वा अत्र अद्यतनी व्याख्यानमाला अत्रैव विरमति। सर्वान् प्रणम्य नमो नमः। नमः सर्वेभ्यो च। बहुत तभी वेद प्रकाश जी, वहाँ बंद करवा दीजिए।